हरिः ओम् नमः सर्वेभ्यः। अष्टाध्यायी परिचयः इत्यस्य अद्य चतुश्चत्वारिंशत्तमः पाठः। अस्मिन् वर्गे सुबन्तप्रक्रियायां त्रिपादिकार्याणि कथं प्रवर्तन्ते इत्यस्य अध्ययनं कुर्मः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माकं वर्गस्य द्वे प्रयोजने अष्टाध्याय्याः आहत्य षट्शतस्य सूत्राणां व्याख्यासहितम् उदाहरणसहितं च अध्ययनं, तथा च अष्टाध्याय्याः प्रथमाध्यायस्य प्रथमपादस्य द्वितीयपादस्य च कण्ठस्थीकरणम्। सुबन्तप्रक्रियायाः पञ्च षट् सोपानानि अस्माभिः पूर्वस्मिन् वर्गे दृष्टानि। तत्र आदौ प्रातिपदिकसंज्ञा विधीयते, तदनन्तरं यथोचितं सुप्रत्ययः विधीयते। इदं सर्वम् अस्माभिः पूर्वस्मिन् एव सप्ताहे अधीतम्। तदनन्तरं प्रक्रियायां विद्यमानाः मुख्याः विषयाः के के इति चेत् तत्र आदौ सुप् प्रत्ययस्य भिन्नाः आदेशाः उक्ताः सन्ति। तदनन्तरम् अङ्गकार्यस्य सोपानानि, अङ्गे नो चेत् अङ्गात् परस्य प्रत्ययस्य परिवर्तनम् एतेषु सोपानेषु सूत्रैः उक्तं वर्तते। तदनन्तरं वर्णकार्यं यणादेशः यान्तवान्तादेशः एकादेशः सर्वाणि सूत्राणि पूर्वस्मिन् वर्गे अस्माभिः अधीतानि। तदनन्तरं च अन्तिमः सोपानः त्रिपादिकार्यं, त्रिपाद्यां विद्यमानानि कार्याणि एतानि सर्वाणि अद्य अस्माभिः अस्मिन् वर्गे अधीयन्ते। तत्र त्रिपाद्याः सन्दर्भेण किञ्चित् सूत्रक्रमम् आदौ वदामि, तदनन्तरं वर्गस्य प्रारम्भं कुर्मः। त्रिपादिं पश्यामः। 821 पूर्वत्रा सिद्धम् इत्यत्र त्रिपाद्याः प्रारम्भः भवति। वस्तुतः तस्मात् पूर्वमेव इत्युक्ते 8116 इत्यत्र पदस्य इति सूत्रं वर्तते। पदस्य इति कश्चन महान् अधिकारः अस्ति। 8116 इत्यस्मात् अस्य प्रारम्भः भवति। अस्मिन् अधिकारे विद्यमानानि कार्याणि पदस्य सन्दर्भेण भवति। इत्युक्ते तत्र आदौ पदसंज्ञा भवेत्। कीदृशी अपि पदसंज्ञा भवितुमर्हति। इत्युक्ते सुप्तिङन्तं पदम् इत्यनेन अपि पदसंज्ञा भवितुमर्हति, नो चेत् स्वादिष्वसर्वनामस्थाने इत्यनेन अपि पदसंज्ञा भवितुमर्हति। परन्तु 8116 इत्यस्मात् अग्रे विद्यमानानि सर्वाणि अपि कार्याणि पदस्य सन्दर्भेण भवन्ति। अस्य अधिकारस्य व्याप्तिः कियत्पर्यन्तं वर्तते इति चेत् स्टार्टिंग फ्रॉम 8116 you complete the entire 8.1, you enter 8.2, complete the entire 8.2 इत्युक्ते त्रिपाद्यां प्रवेशः कृतः। तदनन्तरं 8.3 you go almost at the middle. In 8.3 there is 8355 अपदान्तस्य मूर्धन्यः. So you have this word apadanta, which is exactly opposite of padanta. अतः पदस्य संदर्भेण यानि कार्याणि तानि सर्वाणि अपदम् इत्युक्ते इदानीं पदं नास्ति इति शब्दं यावत् प्रवर्तन्ते. So this is a very beautiful division starting from 8116. तत्र सर्वाणि पदविशिष्टानि कार्याणि सन्ति। तदनन्तरं 8355 इत्यत्र अपदान्तस्य मूर्धन्यः इत्यस्मात् सूत्रात् पद भिन्नस्य इत्युक्ते अपदस्य सन्दर्भेण कार्याणि उच्यन्ते। तत्र अपदान्तस्य मूर्धन्यः इत्यस्मिन् अधिकारे सर्वप्रथमम् इत्युक्ते अयम् अधिकारः एव अपदान्तस्य मूर्धन्यः, अयं सम्पूर्णः अधिकारः षत्वस्य विषये अस्ति। षत्व इत्युक्ते सकारस्य षकारः। सु इति प्रत्ययस्य सप्तमी बहुवचनस्य सुप् इति प्रत्ययः। तत्र रूपं किं भवति? रामेषु इति भवति, मुनिषु इति भवति। अनेन प्रकारेण सकारस्य षकारादेशस्य बहूनि सूत्राणि तत्र वर्तन्ते। रामेषु मुनिषु इत्यत्र तु एकमेव सूत्रम् 8359 आदेश प्रत्ययोः। You can see towards the end of the screen. So that is the only sutram used for subanta prakaranam. परन्तु तत्र अस्मिन् अपदान्तस्य मूर्धन्य इत्यस्मिन् अधिकारे इत्युक्ते अस्मिन् षत्व प्रकरणे बहूनि सूत्राणि सन्ति। शासि वसि घसीनां च। सो शास इत्यस्य शिष्ट इति षकारादेशः भवति। स्तौस्तिरो
स्तौतीन्यो रेवशन्यभ्यासात and so on. उपसर्गात सुनोति सुवति and so on. So for example we say pratishthapanam. Prati plus stha becomes pratishthapanam. That shakara is because of this. So there are many such sutras. अस्मिन् प्रकरणे 8355 इत्यस्मात् आरभ्य अष्टमाध्यायस्य तृतीय पादस्य समाप्ति पर्यन्तम् अयं षत्व प्रकरणस्य अधिकारः वर्तते. अत्र केवलं षत्वं नास्ति, अन्ये अपि आदेशाः सन्ति, परन्तु मुख्यरूपेण षत्वम् एव अस्ति. अतः सामान्यरूपेण षत्वप्रकरणम् इति नाम्ना इदं प्रकरणं प्रसिद्धम्. इदं प्रकरणं 83119 इत्युक्ते अस्माभिः किं दृष्टं, स्टार्टिंग फ्रॉम 8116 इत्यस्मात् आरभ्य 8355 और 54 इति यावत् पदस्य इति अधिकारः. तदनन्तरं 8355 इत्यस्मात् आरभ्य 83119 इत्युक्ते अष्टमाध्यायस्य तृतीयपादस्य अन्तिमं सूत्रं तावत् पर्यन्तम् अपदान्तस्य मूर्धन्यः इत्यत्र षत्व प्रकरणम् अस्ति. अत्र अष्टमाध्यायस्य तृतीयपादस्य अन्तः समाप्तिः भवति. तदनन्तरम् अष्टमाध्यायस्य चतुर्थपादे इम्मीडियेट्ली णत्व प्रकरणं प्रारभ्यते. ऋषाभ्यां नोण समानपदे अट्कुप्पाङ्नुं विवायेपि इत्यस्मात् आरभ्य स्टार्टिंग फ्रॉम 841 अप टू 8439 क्षुभ्नादिषु च इति सूत्रं यावत्. लेट मी शो दिस. So starting from 841 up to 8439 क्षुभ्नादिषु च इति यावत् पर्यन्तं णत्व प्रकरणम् अस्ति. and after णत्व प्रकरणं तस्मादनन्तरम् अन्यानि अवशिष्टानि कारणे ष्टुत्वं वर्तते. संहितायां विद्यमानानि अन्यानि कारणे सन्ति. ष्टुत्वं वर्तते, श्चुत्वं वर्तते, अनुनासिकत्वं वर्तते, द्वित्वं वर्तते, लोपः वर्तते इत्यादिकं पूर्वसवर्णः वर्तते. and then अष्टाध्यायी ends at 6468. अनेन प्रकारेण अत्र त्रिपाद्यां विशिष्टान क्रमेण एव तत्र कार्याणि पाठितानि सन्ति. तस्य एव इदानीम् अध्ययनं कुर्मः. अतः त्रिपाद्याम् आदौ पदकार्यं पदस्य सन्दर्भेण इत्युक्ते 8116 इत्यस्मात् 8355 इत्यस्मिन् प्रकरणे त्रिपाद्याम् इत्युक्ते 821 इत्यस्मात् अग्रे यानि कार्याणि पाठितानि सन्ति तानि अत्र पदकार्यस्य सन्दर्भेण अस्माभिः द्रष्टव्यानि. तदनन्तरम् अपदान्तकार्यम् 8355 अपदान्तस्य मूर्धन्यः इत्यस्मात् अग्रे पाठितानि षत्वविशिष्टानि सर्वाणि कार्याणि. एकमेव सूत्रं तत्र अस्माभिः अध्येतव्यम् आदेशप्रत्ययोः येन सकारस्य षकारादेशः भवति. तदनन्तरं णत्वस्य सूत्राणि, अन्यानि अपि कानिचन सूत्राणि सन्ति. ऋत्वविसर्गमस्ति, हकारस्य ढकारः अस्ति, जष्ट्वमस्ति, चर्त्वमस्ति. एतानि अपि सूत्राणि अत्र त्रिपादिकार्यस्य सन्दर्भेण अस्माभिः अध्येतव्यानि वर्तन्ते. अतः प्रारभामहे. तत्र सर्वप्रथमः विषयः अस्ति पदकार्यम् इति. अतः पुनरेकवारं स्मारयामि. सुबन्तप्रक्रियायां पदसंज्ञा तत्र स्वादिष्वसर्वनामस्थाने तथा च यचिभम् इत्येतयोः द्वयोः सूत्रयोः युगपत् अध्ययनेन किं ज्ञायते इति चेत् सर्वनामस्थान भिन्नः प्रत्ययः, यकारादि भिन्नः प्रत्ययः, अजादि भिन्नः प्रत्ययः अग्रे अस्ति चेत् प्रातिपदिकस्य प्रकृतेः पदसंज्ञा विधीयते. इयं पदसंज्ञा सर्वेषु प्रत्ययेषु परेषु भवति. इत्युक्ते सुप् प्रत्ययेषु परेषु भवति, स्त्री प्रत्ययेषु परेषु भवति, तद्धित प्रत्ययेषु परेषु अपि भवति. केवलं तत्र प्रत्ययः कीदृशः स्यात् इति चेत् सर्वनामस्थानसंज्ञकः प्रत्ययः न भवेत्, यकारादिप्रत्ययः न भवेत्, अजादिप्रत्ययः च न भवेत्. इदानीं तत्र तद्धितप्रकरणे तथा च तत्र स्त्रीप्रकरणे अपि पदसंज्ञायाः विशेषं प्रयोजनं वर्तते. परन्तु तस्मिन् विषये इदानीं चिन्ता मास्तु. इदानीं केवलं सुबन्तप्रकरणे सुबन्तप्रक्रियायां पदसंज्ञायाः किं प्रयोजनं तत् पश्यामः. तत्र सुबन्तप्रक्रियायां प्रातिपदिकस्य पदसंज्ञा या भवति तस्याः उपयोगः केवलं हलन्तशब्दानां प्रक्रियासु विद्यते. इत्युक्ते अजन्तशब्दानां प्रक्रियासु अपि तत्र पदसंज्ञा अस्ति, परन्तु अस्याः पदसंज्ञायाः विशिष्टं किमपि कार्यम् अष्टाध्याय्याम् उक्तं न वर्तते. इत्युक्ते राम प्लस भ्याम इत्यत्र भकारादिप्रत्ययः अस्ति. अतः राम इत्यस्य पदसंज्ञा अवश्यम् अस्ति, परन्तु तस्याः पदसंज्ञायाः किमपि प्रयोजनं नास्ति, कोऽपि उपयोगः न वर्तते. परन्तु मरुत् इति हलन्तशब्दः, मरुत् प्लस भ्याम
इत्यत्र मरुत् इति शब्दस्य या पदसंज्ञा भवति तस्य अत्र प्रक्रियायां विशेषं प्रयोजनम् अस्ति। पदसंज्ञायां सत्यां जष्ट्वे कृते मरुद्भ्याम् इति रूपं सिद्ध्यति। अनेन प्रकारेण सुबन्तप्रक्रियायां प्रातिपदिकस्य पदसंज्ञायाः उपयोगः हलन्तशब्दानां सन्दर्भेण एव भवति। अजन्तशब्दानां सुबन्तप्रक्रियासु प्रातिपदिकसंज्ञायाः किमपि प्रयोजनं न वर्तते। इदानीं प्रत्ययानां प्रत्यक्षरूपेण परिगणनं कुर्मः। तत्र सु औ जस् अम् औट् इत्येते सर्वे प्रत्ययाः अजादयः सन्ति। सु इति प्रत्ययः हलादि अस्ति, परन्तु हलन्तशब्दानां सन्दर्भेण सु प्रत्ययस्य लोपः एव भवति। अस्माभिः अग्रे सूत्रम् अध्येतव्यम्। अतः हलन्तशब्दानां सन्दर्भेण सु प्रत्ययस्य लोपे कृते तत्र सुबन्तस्य एव पदसंज्ञा जायते। प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन सुप्रत्ययस्य लोपे कृते अपि सुप्रत्ययान्तमूलं प्रातिपदिकं तस्य एव तत्र पदसंज्ञा भवति। अतः विशेषरूपेण स्वादिष्व सर्वनामस्थाने इत्यनेन पदसंज्ञायाः किमपि प्रयोजनं नास्ति। सो सु औ जस् अम् औक्षष्टा इति सर्वे अजादयः प्रत्ययः सर्वनामसंज्ञकः तान् विहाय अग्रे किमस्ति? भ्याम् भिस् भ्यस् तथा सुप् एतेषु चतुर्षु प्रत्ययेषु परेषु प्रातिपदिकस्य पदसंज्ञा भवति। So if you scan all the 21 pratyayas, you will see that su is gone because su anyway gets eliminated. Au just is akaradi because ja ityasya itsamnya asti. Ouchasta, then bhyam bhis iti asmabhi pariganitam. Nge ngasi ngas os am ni os सर्वं तत्र निर्गतम। भ्यस् तथा सुप भकारादि त्रयः प्रत्ययः भ्यां भिस् भ्यस् तथा च सकारादि एकः प्रत्ययः सुप इत्येव प्रत्ययाः सर्वनामस्थान भिन्नाः यकारादि भिन्नाः अजादि भिन्नाः प्रत्ययाः एतेषु चतुर्षु प्रत्ययेषु परेषु प्रातिपदिकस्य पदसंज्ञा भवति। तदनन्तरम् अन्यः अपि एकः अत्र विशेषः अस्ति। षष्ठी बहुवचनस्य आम् इति प्रत्ययः वस्तुतः अजादि अस्ति, परन्तु केषुचित् स्थलेषु आम् इति प्रत्ययस्य नुडागमः भवति। नुट् इति आगमः तत्र आद्यवयवरूपेण विधीयते। अयम् आगमः नुट् प्लस् आम् इति स्थिते अस्मिन् आगमे कृते नुट् प्लस् आम् इति स्थिते अग्रे इत्संज्ञा लोपम् इत्यादिकं कृत्वा नाम इति सिद्धे इदानीं नाम इत्यस्य एव प्रत्ययसंज्ञा भवति। अत्र नाम इति हलादि इत्युक्ते नकारादि प्रत्ययः अस्ति। अतः अस्य नकारादित्वात् नाम प्रत्यये परे प्रातिपदिकस्य पदसंज्ञा भवति। इत्युक्ते केवलम् आम् इति अस्ति चेत् प्रातिपदिकस्य पदसंज्ञा न भवति, परन्तु नुडागमः यदा भवति, कदा नुडागमः भवति इति अनन्तरं पश्यामः, परन्तु यदा नुडागमः विधीयते तदा अस्मिन् नुडागमे कृते नाम इति सिद्धे नकारादित्वात् प्रातिपदिकस्य पदसंज्ञा भवति। एवमेव आम् इति प्रत्ययस्य कुत्रचित् सुडागमः भवति। सुट् इति अपि आगमः भवति। सुडागमे कृते साम इति सिद्धे तत्रापि प्रातिपदिकस्य पदसंज्ञा संभवति। अत्र मया नुडागमस्य उदाहरणं दत्तमस्ति। अत्र नकारादित्वात् प्रातिपदिकस्य पदसंज्ञा भवति। तत्र उदाहरणं किं? शश इति षकारान्तः शब्दः। तत्र आम् इति प्रत्यये कृते षट्चतुर्भ्यश्च इति सूत्रेण नुडागमे कृते शश प्लस नाम इति स्थिते इदानीं प्रत्ययस्य नकारादित्वात् शश इत्यस्य पदसंज्ञा जायते। शश इत्यस्य पदसंज्ञायां लब्धायां पदान्तशकारस्य, because now it is a pada, all the pada karya will happen, पदान्तशकारस्य झलाञ्जसोन्ते इति जष्ट्वे कृते षड प्लस नाम अग्रे अनुनासिकत्वे अग्रे ष्टुत्वे कृते षड प्लस नाम अग्रे अनुनासिकत्वे कृते षण प्लस नाम षण्णाम इति अंतिमं रूपं सिद्ध्यति। So somebody is saying अधुना षष् इत्यस्य षड् इति कथं? तत्र पदसंज्ञायां सत्यां षष् इत्यस्य षड् इति भवति। So this is fundamentally about सुप्रत्ययेषु परेषु प्रकृतेः पदसंज्ञा कथं भवति। इदानीं पदसंज्ञा संबंधीनि बहूनि कार्याणि अस्माभिः पूर्वमेव हल संधि प्रकरणस्य संदर्भेण एव अधीतानि। So this is the reason the classes are organized in such a precise manner that look at the names. पदान्ते हल संधौ आदेशः,
padante hal sandho agama. So anytime you want to refer to a padanta karya, all that you have to refer is class number 34 and 35. पदांत कार्यम हल संधौ यत्र यत्र भवति तानि सर्वाणि अपि पदांत कार्याणि अत्र सुबंत प्रक्रियायाम् अपि अवश्यं संभवन्ति यथा न लोप प्रातिपदिकान्तस्य प्रातिपदे सम्यकं यत् पदं तस्य अन्तिमनकारस्य लोपः भवति. वी हैव सीन दिस सूत्रम 827 न लोप प्रातिपदिकान्तस्य atman plus bhyam. It must be in one of those classes. Here, see, the first sutram in padante hal sandhavadesha na lop of pratipadikantasya. So atman plus bhyam ityatra atman ityasya padasamnyayam satyam प्रातिपदिक सम्यकस्य पदस्य अंतिम नकारस्य लोपे कृते आत्मभ्याम इति अंतिमं रूपं सिद्ध्यति. चोः कुहु पदान्ते चकारस्य कुत्वं वणिज् प्लस भ्याम इत्यत्र वणिज् इति प्रातिपदिकस्य स्वादिष्व सर्वनामस्थाने इत्यनेन पदसंज्ञायां सत्यां चोः कुहु इत्यनेन कुत्वे कृते वणिग्भ्याम इति रूपं सिद्ध्यति. झलाञ्जशोन्ते मरुत् प्लस भ्याम इत्यत्र मरुत् इत्यस्य पदसंज्ञायां सत्यां झलाञ्जशोन्ते इति जष्ट्वे कृते मरुद्भ्याम इति रूपं सिद्ध्यति. Those of you who have already started working on the Abhyasa Pustakam might have already finished this prakriya. These functions, like these transformations, Jhalanja Shonte and Nalop of Pratipadikantya are already known to you. Atra kimapi nutanam nasti. Sasajushoruhu Padanta Sakarasya Rutvam Sambhavati. Payas plus Bhyam इत्यत्र पयस् इति प्रातिपदिकस्य पदसंज्ञा भवति. पदसंज्ञायां सत्यां ससजुषोरुः इति ऋत्वे पयरु प्लस भ्याम हशिच इति उत्वे पय उ भ्याम आद्गुणे पयोभ्याम इति रूपं सिद्ध्यति. So how beautifully all such rupas you are now able to construct purely because we have studied these sutras in the previous module in a systematic manner. खरिच पदान्ते झल वर्णस्य चर्त्वं संभवति. सुहृद प्लस सप्तमी बहुवचनस्य सुप् प्रत्ययः. अत्र सुहृद इति प्रातिपदिकस्य पदसंज्ञायां सत्यां खरिच इत्यनेन चर्त्वे कृते सुहृत् सु इति रूपं सिद्ध्यति. इदानीम् अग्रे एतानि सर्वाणि कार्याणि तु अधीतपूर्वानि. इदानीम् अग्रे अस्मिन् वर्गे कानिचन पञ्चशाणि कार्याणि अस्माभिः नूतनरूपेण द्रष्टव्यानि यानि विशेषरूपेण केवलं सुबन्तप्रक्रियायाम् एव प्रयुज्यन्ते. यथा ह्यस्तनपाठे अपि अमिपूर्वः प्रथमयोः पूर्वसवर्णा इत्यादीनि कार्याणि अस्माभिः दृष्टानि तथैव अद्य अपि विशेषरूपेण सुबन्तप्रक्रियायाम् उपयुक्तानि कानिचन कार्याणि अत्र अस्माभिः द्रष्टव्यानि. तत्र प्रथमं कार्यं तस्य अध्ययनात् पूर्वम् इदानीं नलोपः प्रातिपदिकान्तस्य 827 इति सूत्रस्य किञ्चित् पुनरावलोकनं कुर्मः. So you have this 827 नलोपः प्रातिपदिकान्तस्य प्रातिपदिक सम्यकं यत् पदं तदन्तस्य नकारस्य लोपः स्यात्. स्टॉक एग्जांपल इज राजन प्लस भ्याम. परन्तु अस्मात् सूत्रात् अनन्तरं इमीडिएटली नेक्स्ट कश्चन निषेधः अत्र वर्तते. न नि संबुद्ध्योः. So some of you actually encountered this while doing the worksheets in the Sandhi Prakaranam. So this is the rule that was Gunin plus Janihi or something was the question. This is the rule that was used over there. So na ni sambuddhyoho pratipadikaantam yat padam tadantasya nakarasya ni pratyये परे. नी is a सप्तमी एकवचन तथा च संबुद्धि प्रत्यये परे इत्युक्ते प्रथमा संबोधनस्य एकवचनं लोपः न भवति. प्रातिपदिकान्तं ज यत्पदं तदन्तस्य नकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपे प्राप्ते सप्तमी एकवचनस्य प्रत्यये परे संबोधन एकवचनस्य प्रत्यये परे च लोपः न भवति. So that's the sutram. Because the sutram is very simple, I am just directly going to the sutra slide. Otherwise, I usually explain it with a separate slide, but let's directly go to the sutra wording now. So, na ni sambuddhyoho nasya ityukte nakarasya lopaha न स्यात्. नौ इत्युक्ते ङि प्रत्यये परे संबुद्धौ च प्रातिपदिकान्तस्य पदस्य न लोपः संबुद्ध्योः ङि संबुद्ध्योः न. There is one point that students usually get confused, so I wanted to mention. You might say you are not confused, but that's okay. If you see 827 अत्र अपि न इति अस्ति. न लोपः प्रातिपदिकान्तस्य. अग्रिमं सूत्रम् अत्रापि न इति अस्ति. न ङि संबुद्ध्योः.
परन्तु एतयोः द्वयोः नकारयोः मध्ये भेदः वर्तते। प्रथमे सूत्रे विद्यमानः यः नकारः सः नलोपः इति अस्ति, नाट् न लोपः। सः नकारः इत्युक्ते न भवति निषेधरूपकः नकारः नास्ति, अपि तु न इत्युक्ते नकारस्य लोपः इति रूपेण। अतः अस्य सूत्रस्य उच्चारणमपि नलोपः इति करणीयं, न हि न लोपः इति न वक्तव्यम्। नलोपः इत्युक्ते नकारस्य लोपः। अग्रिमसूत्रे तु विद्यमानः न इत्यनेन निषेधः अत्र निर्दिश्यते। इत्युक्ते ङी प्रत्यये परे सम्बुद्धि प्रत्यये परे च नकारस्य इत्युक्ते नलोपः, सः विषयः अत्र अनुवर्तते, नलोपः न भवति। अतः न लोपः न भवति इति अत्र आशयः। अतः नलोपः प्रातिपदिकान्तस्य इत्यनेन जायमानः नकारलोपः ङिप्रत्यये परे संबोधन एकवचनस्य प्रत्यये परे च न भवति। Somebody is asking, will the pratipadikam continue to get padasamya or not? Obviously the pratipadikam will continue to get padasamya. पदसंज्ञायाः निषेधः नास्ति, केवलं नकारलोपस्य विशिष्टस्य सूत्रस्य तत्र निषेधः कृतः वर्तते। किम् उदाहरणं? Somebody has already given an example in the chat. So आत्मन् प्लस सु संबुद्धेः एक संबुद्धि प्रत्यय संबोधनस्य एकवचनम्। अत्र सु प्रत्ययस्य आदौ लोपः क्रियते। You don't need to know the sutram at the moment, परंतु सु प्रत्ययस्य लोपे कृते आत्मन् इति स्थिते तस्य पदसंज्ञा भवति। कथं भवति? सुप्तिङन्तं पदमित्यनेनैव भवति। यतोहि सु इति प्रत्ययस्य लोपः कृतः, प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन तत्र प्रत्ययलक्षणत्वम् इत्युक्ते पदत्वम् अस्ति। अतः आत्मन् इत्यस्य पदसंज्ञायां जातायां प्राप्तायां किं भवति? न लोपः प्रातिपदिकान्तस्य इत्यनेन तत्र लोपः प्राप्नोति। परन्तु अत्र किमस्ति? संबोधने एकवचनस्य प्रत्ययः अस्ति, न हि सम्बुद्ध्योः इति लोपः न भवति। अतः अन्ते हे आत्मन् इत्येव रूपं सिद्ध्यति। अनेन प्रकारेण संबोधि एकवचनस्य अत्र उदाहरणं दत्तम् अस्ति, परन्तु सूत्रे ङी तथा सम्बुद्ध्योः इति उभयथा उक्तमस्ति। इदानीं ङी इत्यस्य विषये पश्यामः। If you have Atman plus if you have me, अत्र किं भवति पश्यामः। आत्मन् इत्यस्य पदसंज्ञा एव नास्ति। किमर्थमिति चेत् अत्र अजादि प्रत्ययः अस्ति। आत्मन् इत्यस्य पदसंज्ञा एव नास्ति। आत्मन् प्लस ङी, ङकारस्य लोपे कृते आत्मन् प्लस इ आत्मनि, सो इट्स अ सिंपल फॉर्म आत्मनि इत्यत्र रूपं सिद्ध्यति। परंतु किं भवति? केषुचित् वैदिक प्रयोगेषु, ओन्ली इन सर्टन वैदिक प्रयोगास्, नॉट इन लौकिक संस्कृतम्, केवलं केषुचन वैदिक प्रयोगेषु कुत्रचित् ङी इत्यस्य लोपः भवति। ङी इत्यस्य लोपे जाते इदानीम् आत्मन् इत्यस्य पदसंज्ञा संभवति। अस्यां स्थितौ अग्रे नकारस्य लोपः मा भूत् इति ज्ञापयितुम् अत्र अस्मिन् सूत्रे ङी इति विषयः इति प्रत्ययः महर्षिभिः स्थापितः वर्तते। अतः अत्र अस्माभिः आत्मन् प्लस सु संबुद्धि इत्यस्य उदाहरणमेव दृष्टं। ङी प्रत्ययस्य ग्रहणं केवलं वैदिक रूपसिद्ध्यर्थमस्ति, तत्यजामः। लौकिक संस्कृते आत्मन् प्लस ङी इत्यत्र आत्मन् शब्दः पदसंज्ञकः एव नास्ति, यतोहि तत्र ङी इति अजादि प्रत्ययः अग्रे वर्तते। यदि अयं शब्दः पदसंज्ञकः नास्ति तर्हि तत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपस्यापि प्रसक्तिः नास्ति। प्रसक्तिः नास्ति चेत् तस्य निषेधः अपि नावश्यकः। परन्तु वैदिक संस्कृते कथञ्चित् प्रत्ययस्य लोपे कृते तत्र प्राप्तस्य नकारलोपस्य निषेधार्थम् इदं ङी इति ग्रहणम् अत्र आवश्यकम् अस्ति। यो वेद निहितं गुहायां परमे व्योमन् इज अ वेरी फैंटास्टिक एग्जांपल। परमे व्योमन् इति विशेषण विशेष्यं, परमे इति सप्तमी एकवचनं, व्योमन् इति अपि सप्तमी एकवचनं। तत्र व्योमन् प्लस ङी इत्यत्र ङी प्रत्ययस्य लोपे कृते व्योमन् इति स्थिते नकारस्य लोपे प्राप्ते अत्र अस्मिन् सूत्रे ङी इति ग्रहणेन तस्य लोपः न भवति। I think this उदाहरण is quoted somewhere, maybe Kashika or maybe Kaumudi. Uh, somewhere I forgot now. Maybe Siddhanta Kaumudi. नङी संबुद्ध्योः। हे राजन्, ङौ तु छन्दस्य उदाहरणं। परमे व्योमन् इट्स रिटन ओवर हियर। So this is a very beautiful, this is a very beautiful verse in one of the Vedas. सत्यं ज्ञानं, सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोष्णुते सर्वान् कामान्
सह ब्रह्मणा विपश्चिता, समथिंग लाइक दैट, आई लर्नड इट बैक इन स्कूल. एनीवे, सो अत्र व्योमन इति सप्तमी एकवचनस्य रूपम् अस्ति, अत्र नकारस्य लोपः न भवति. बट फॉर आर कोर्स नी इति नावश्यकं, केवलं सम्बुद्ध्योः इत्येव अत्र पर्याप्तम्. अग्रे अस्मिन् सूत्रे एकं वार्तिकमपि पाठ्यते, सरलमेव वार्तिकं. वा नपुंसकानाम् इति वक्तव्यम्. नपुंसकलिङ्गः यः शब्दः, तस्य संदर्भेण अयं निषेधः विकल्पेन एव प्रवर्तते. इत्युक्ते लोपे कृते अपि रूपं सिद्ध्यति. हे नाम, हे ब्रह्म, हे कर्म. नो चेत् लोपं विना अपि रूपं संभवति. हे नामन्, हे ब्रह्मन्, हे कर्मन्. अनेन प्रकारेण उभयथा रूपं संभवति. अतः नपुंसकलिंगवाचक शब्दस्य विषये अयं निषेधः विकल्पेन एव प्रवर्तते. पक्षे नकारलोपः अपि अवश्यं भवति. ब्रह्मन् नपुंसकलिंगे तत्र संबुद्धि प्रत्यये परे सुप्रत्ययस्य लोपे कृते ब्रह्मन् इति स्थिते सुप्तिङन्तं पदमित्यनेन पदसंज्ञायां प्राप्तायां तस्य पदसंज्ञकस्य ब्रह्मन् इति प्रातिपदिकस्य अन्तिमनकारस्य न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपे प्राप्ते नगि संबुद्ध्योः इत्यनेन निषेधे संपूर्णरूपेण निषेधे प्राप्ते वा नपुंसकानाम् इति वक्तम् इति वार्तिकेन अयं निषेधः विकल्प्यते. नो चेत् न लोपः विकल्प्यते कथमपि वक्तुं शक्नुमः. अतः अन्ते नकारलोपं विना हे ब्रह्मन् तथा च नकारलोपे कृते हे ब्रह्म इति उभयथा रूपं सिद्ध्यति. एतत् सर्वं नगि संबुद्ध्योः इति सूत्रस्य विषये. सो देयर वाज ओनली वन निषेध, न लोपः प्रातिपदिकान्तस्य, तदनन्तरं नगि संबुद्ध्योः. तदनन्तरं किञ्चित् अनन्तरं गच्छामश्चेत् तत्र मुख्यरूपेण सुबन्तप्रक्रियायां प्रयुज्यमानं सूत्रमस्ति संयोगान्तस्य लोपः रात्सस्य. तत्र रात्सस्य इति सूत्रम् इदानीं त्यजामः, केवलं संयोगान्तस्य लोपः इति सूत्रस्य अध्ययनं कुर्मः. So Sanyoganta Silopa, again, we will not be able to see clear examples at the moment. We have a lot of background to be built, but I'll just quickly explain the sutra because it is extremely simple to understand. Sanyogantasya lopaha. Sanyogantam yat padam. यदि पदस्य अन्ते संयोगः विद्यते. संयोगः इत्युक्ते तस्मात् अनन्तरं स्वरः न स्यात्. यथा इन्द्र इत्यत्र पदस्य अन्ते संयोगः नास्ति, इत्यत्र पदस्य अन्ते तु अकारः अस्ति. परन्तु इन्द्र इत्यत्र अकारः नास्ति इति चिन्तयामश्चेत् इन्द्र न दर इति संयोगः कथञ्चित् पदस्य अन्ते अस्ति इति वक्तुं शक्यते. That was a hypothetical example. परंतु संयोगान्तं यत् पदं यत्र पदस्य अन्ते संयोगः जायते प्रक्रियायां तत्र तदन्तस्य इत्युक्ते तस्य संयोगस्य अन्तिमवर्णस्य इत्युक्ते द सेकेंड component in that संयोग or the last component in the संयोग तस्य लोपः भवति. अतः संयोगान्तस्य पदस्य लोपः संयोगान्तस्य पदस्य अन्तिमवर्णस्य लोपः भवति. As I mentioned, I will not be able to explain full examples because we don't have that machinery built up, but I'll just give you some glimpses of how where this sutra is used. So bhavat iti shabdah, bhavan katham asti, that bhavat. Bhavat iti shabdah, tasya supratyaya prathama ekvachanasya रूपे. In the siddhi of the word bhavan, the penultimate step is bhavanta. What happens is there is a bhavata, there is a numagama that comes and sits. Numagamaha antyat achat para antyat achaha paraha vidhiyate. So the numagama comes and sits after the akara. So you have bhava n, half n and half t. Su goes away. So you have bhava n t. Va becomes va. So you have bhava n t. That's what is shown over here. अत्र इदं पदसंज्ञकमस्ति. पदस्य अन्ते विद्यमानस्य तकारस्य संयोगान्तस्य लोपः इत्यनेन लोपे कृते भवान् इति प्रथमैकवचनस्य रूपं सिद्ध्यति. एवमेव विद्वस् इति शब्दे नुमागमे कृते, नाउ प्रक्रिया इज एक्जेक्टली सिमिलर. नुमागमे कृते विद्वन्स, आकारादेशे कृते विद्वान्स. तत्र so see what is happening. There are actually two s's in the sequence. You have vidvas s. That su pratyay is removed. There is a sutram which we will learn all the way towards the end of this module. Su is removed. So the only thing that remains is vidvas. There is a numagama. So vidvanas akaradesha dirgha bhavati. So vidvanas, that is written over here. Tatra antima sakarasya lope krute vidvan iti rupam siddhyati. अन्यदपि एकं तिङन्त प्रक्रियायाः उदाहरणं पठ इति धातुः.
तत्र लङ्लकारे लङ्लकारस्य अन्ति इति प्रत्ययः अन्ति इत्यस्य इकारस्य कथञ्चित् लोपे कृते अन्त् हाफ् त सो न एण्ड् त इति तत्र प्रत्ययः जायते पठ प्लस् लङ् इत्यत्र तस्य अन्त इति प्रत्ययस्य योजनेन अपठन्त इति उपान्त्यसोपाने रूपं सिद्ध्यति तत्र न लोपः तत्र संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपे कृते अपठन् इति रूपं सिद्ध्यति अनेन प्रकारेण संयोगान्तस्य लोपः इत्यत्र संयोगान्तं यत् पदं तदन्तस्य अत्र लोपः क्रियते somebody saying gavanch iti shabdapathat praptam so so we'll not this is one of the very complex words so I will not be teaching that in the course but because you have pointed let's go there अत्र गवांग इति पश्यामश्चेत् अत्र सेम हियर गवांच तत्र चकारस्य लोपे कृते संयोगान्तस्य लोपः इत्यनेन अन्तिमवर्णस्य लोपे कृते गवान् इति सिद्ध्यति वेरी नाइस सो this is I think one of the very rare examples where you have the sanyoga in the pratipadika stage itself agre gacchamaha so let's go back to the list we were on 8 to 23 संयोगान्तस्य लोपः there is an immediate niyama sutram associated with it ratsasya but we will skip that then everything else dhicha jhalo jhali rasvadangat ita iti and so on are all in tiganta prakaranam then we have one of the most important sutram chohokuhu 8 to 30 chohokuhu which we have already studied tasmad anantaram vidyamanam sutram ho dhaha bahu saralam sutram ho dhaha again many times students make mistake so I am just iterating this I am not saying you are making mistakes but if there is a chance so choho kuhu ityatra visargah asti hodhaha ityatra visargah nasti it is not hodhaha it is just hodhaha because it is simply haha followed by dhaha and that haha visarga तस्य स्थाने ओकारः सो विसर्गस्य ओकारः अस्ति इति न वक्तुं शक्यते परन्तु बिकॉज देयर इज अ संहिता बिटवीन ह सु एंड ढ finally that okara by hasicha and adgunah is created so that is hodha whereas here in the previous sutram it is actually chu iti shabdasya shashti ekvachanam so choho iti tatra sadhoho अनेन प्रकरण चोहो इति तत्र विसर्गः अस्ति होढः इत्यत्र तु तत्र सन्धिकार्यं कृतमस्ति अतः होढः इट्स नॉट हः गेटिंग टू sorry it is not ho ho so there is no extra visarga at the end so होढः इति तत्र सूत्रम हस्य ढः स्यात् सो वेरी सिंपल जस्ट लाइक चोहो कुहु कः अर्थः च वर्गीय वर्णस्य क वर्गीय वर्णः एवमेव हस्य ढः स्यात् पदान्त हकारस्य ढकारादेशः भवति झलि पदान्ते च सो तत्रापि चोहोकु इत्यत्रापि झलि पदान्ते the jhali part is used in the tiganta prakriya so we'll keep that aside atra padante iti asmabhi vishesha rupena adhyetavyam अतः पदान्ते विद्यमानस्य हकारस्य ढकारादेशः भवति अपदान्ते हकारस्य झल् वर्णे परे ढकारादेशः भवति सो पदान्तस्य उदाहरणं सुबन्त प्रक्रियायां द्रष्टुं शक्यते लिह इति प्रातिपदिकं द वन हू लिक्स सो फॉर एग्जांपल मधुलिह इत्युक्ते हनी बी मधु इति तस्य लिकिंग सो मधोः मधु मधुलेडी इति तत्र विग्रहः अस्ति मधुलेडी द वन हू लिक्स द नेक्टर सो दैट इज मधुलिह और लिह लिह इति प्रातिपदिकं हकारान्तं प्रातिपदिकम् अस्ति आई थिंक इट इज देयर इन आवर लिस्ट तत्र लिह इत्यस्मात् भ्यां प्रत्यये कृते अत्र लिह इत्यस्य पदसंज्ञा होढः 8 to 31 इत्यनेन पदान्त हकारस्य ढकारादेशः भवति होढः अतः लिढ प्लस भ्यां देन यू गो टू जश्त्वम 8 to 39 झलाञ्जशोन्ते जश्त्वे कृते लिढ भ्याम इति रूपं सिद्ध्यति and as I mentioned apadanta hakarasya jhali pare dhakaradesha that is used in the dhatu prakriyas so here is an example of the kridanta prakriya muh dhatoh kta pratyay krite muh plus dh ityatra hodhah ityanena hakarasya ढकारः मुढ plus dh ढ्रलोपे ढोढे लोपः इत्यनेन ढकारस्य लोपः remember I had mentioned this sutram ढोढे लोपः and rori
constant revision is necessary, otherwise it will be difficult to follow the course. So मूढ plus ढ, ढोढे लोपा इत्यनेन प्रथमढकारस्य लोपः, प्रथमढकारस्य लोपः, प्रथमढकारस्य लोपे कृते मूढ ढलोपे पूर्वसे दीर्घोण इति मूढ इति शब्दः सिद्ध्यति. अत्र झलि परे अपदान्तहकारस्य ढकारादेशः कृतः अस्ति. So there is a comment over here, the word lick in English, licking, is also very similar to lih word. So that's correct, but I don't know if there is any similarity between the two languages or if there is an etymological relationship between the two. But the meanings are very similar. So lih is the one who licks, and lick, lick is also the same meaning. Now let's go a little bit ahead. Now comes a little bit of Ha. So there is a question, somebody is asking, Asyapi kashana niyamaha vartate va. Correct. So I missed telling that. I'm not going to teach those niyamas because those words we are not going to see. But if you see hod haha, this is the utsarga. And then there are three apavadas or three special cases. Dader dhator ghaha. So dader dhator ghaha iti sutrena dhakarasya sthane ghakaradesha bhavati. So for some specific dhatus, ha becomes gh. So for example, dah iti dhatu asti, tatra dagdha iti bhavati. So ha is becoming gh, and then by jashtvam it is becoming g, so dagdha. Duh ityasya dugdha iti bhavati. Same, duh becoming dugh, and then by jashtva it is becoming dugh, so dugdha. So that dader dhator ghaha converts ha to gh. Then there is a sutram vadruha muha shnuha shniham. तत्र विकल्पः वर्तते चतुर्णां शब्दानां विषये द्रुह मुह श्नुह स्निह. सो फोर धातुस् एतेषां विषये विकल्पः अस्ति. इत्युक्ते ढ इति अपि आदेशः संभवति तथा च घ इति अपि आदेशः संभवति. सो मुह प्लस क्त, if you do the ढकारादेश it will be मूढ़. If you do the घकारादेश मुघ ध, and then by jashtvam mugdha, so mugdha. So mudha and mugdha both come from muha. Similarly, shnuha and shniha, sneedha and snigdha, both are possible because there is a vikalpa. And finally, nahodhaha, nah iti dhatoho dhakaradeshaha bhavati. So in this way, the utsarga is hakarasya ghakaradeshaha. त्रिभिः सूत्रैः विशेषरूपेण भिन्नाः आदेशाः उक्ताः सन्ति. एते सर्वे, if we decide, if you, we not we, you, if you decide to study the entire Subanta Prakaranam, then you will learn all these, because 8 to 32, 8 to 33, 8 to 34, all are required in the prasiddhi of certain halanta words. But for now, we have restricted our study to a limited set of 70 words. For those 70 words, दादेर धातुर्घः वाद्रुह मुहश्नोष्णिहां नहोधाः इत्येतेषाम् अध्ययनं नावश्यकं, केवलं होढः इत्यस्यैव अध्ययनम् अत्र आवश्यकम् अस्ति. Any more questions? I think I have answered everything that is appearing over here. If there are any questions, you can raise your hand. Okay, agre gacchamaha. Let's scan the sutra patha. So we have this hod haha and so on. Then there is jhalan jashonte. So we have studied jhalan jashonte. After that, a bunch of sutras are specifically about the nishthanatvam. So kta pratyay, the takara becoming nakara. So the whole set of sutras over here, starting from Radabhyam Nishtato Na Purvaste Chadaha Sanyoga Terato Dhator Yanvata and so on. Shushakaha, so Shushka, Pachovaha, Pakva, Kshayo Maha, Prastyonyatarasyam, and so on. So all these other sutras that are specific to the Adesha of the Kta Pratyaya. We'll study that as part of that in the Krudanta study. After that, there is a few more sutras, Kvin Pratyaseku, Nasherva, and so on. We are going to skip all that and we are directly going to go to one of the very important sutras, Mono Dhatoho. So let's take a look at this Agrimam Sutram. Mono Dhatoho. Tatra kachit pithika asmabhi adau adhyetavya. पूर्वस्मिन् सप्ताहे मया उक्तमासीत् केचन धातु सम्यकाः शब्दाः अपि प्रातिपदिक सम्यकाः सन्ति. इत्युक्ते कश्चन धातुः अस्ति, तस्मात् धातोः विशिष्टः कश्चन कृत् प्रत्ययः विधीयते. यथा क्विप् इति प्रत्ययः अस्ति, विच् इति प्रत्ययः अस्ति,
क्विन् इति प्रत्ययः अस्ति। एतादृशाः केचन प्रत्ययाः सन्ति ये सर्वापहारिणः प्रत्ययाः सन्ति। इत्युक्ते एतेषां प्रत्ययानां प्रत्येकं वर्णस्य लोपः भवति। प्रत्येकं वर्णस्य इत् संज्ञा भवति इति नोक्तं मया। प्रत्येकं वर्णस्य कथञ्चित् भिन्नैः सूत्रैः लोपः भवति। यथा क्विप इत्यत्र पकारस्य इत् संज्ञा भवति, लोपः भवति। ककारस्य अपि इत् संज्ञा भवति, लोपः भवति। तत्र वि इति अवशिष्यते। इकारः उच्चारणार्थः अस्ति, अतः तस्य लोपः भवति। व इति अवशिष्यते, तस्य षष्ठाध्याये विद्यमानेन सप्तमाध्याये ऐ थिङ्क् वीरप्रोक्तस्य संवेर् वेर् इस् वीरप्रोक्तस्य षष्ठाध्याये वीरपृक्तस्य 6167 इत्यनेन सूत्रेण लोपः भवति। सो इवेंचुअली एवरीथिंग इज गॉन, तत्र किमपि न अवशिष्यते। एतादृशः प्रत्ययः सर्वापहारी प्रत्ययः, सर्वम् अपहरति इत्यतः अपहृतं, तस्य किमपि न अवशिष्टम् इति सर्वापहारी प्रत्ययः नाम्ना ज्ञायते। अस्य प्रत्ययस्य संपूर्ण लोपे रूपेण लोपे कृते धातोः एव कृदन्तत्वम् अपि अस्ति। सो क्विप इज अ कृत प्रत्यय, सो धातु प्लस क्विप इज अ कृदंत। क्विप प्रत्यय से लोपे कृते अपि धातोः कृदन्तत्वम् अस्ति। कृत तद्धित समासाश्च इत्यनेन तस्य प्रातिपदिक संज्ञा अस्ति। अनेन प्रकारेण विशिष्टानि धातु सम्यक शब्दानि, विशिष्टाः धातु सम्यक शब्दाः प्रातिपदिक संज्ञकाः अपि अत्र एतेषु प्रत्ययेषु परेषु भवन्ति। सो धातोः सर्वापहारी कृत प्रत्ययः विधीयते चेत् धातु धातु सम्यकस्य प्रातिपदिकस्य निर्माणं भवति। इदानीम् अस्मात् प्रातिपदिकात् भ्याम भिस् भ्यस् इति प्रत्ययः यदा विधीयते तदा तत्र प्रकृतेः स्वरूपं किम् अस्ति? सो व्हेन यू हैव द भ्याम प्रत्यय एडेड टू दैट प्रकृति, अत्र प्रकृतेः स्वरूपं प्रकृति धातु संज्ञका अपि अस्ति, प्रकृति प्रातिपदिक संज्ञका अपि अस्ति, तदनन्तरं च प्रकृति पदसंज्ञका अपि अस्ति। स्वादिश्व सर्वनामस्थाने इत्यनेन पदसंज्ञा भवति। So three samyas are simultaneously applicable. So धातु संज्ञकस्य प्रातिपदिकस्य निर्माणं भवति, तस्य पदसंज्ञा यदा भवति तदा अग्रे विशिष्ट रूपेण किंचित कार्यम् उक्तम् अस्ति. So there are many karyas that have been told. We have to study only a handful of them. So where is this 8 2? So I think only two karyas we are going to study. We are going to talk about mono dhatoho, this one, and we are going to study rvopadhayaha dirghaha ikaha. So this one, 8 to 76. पूर्णिमा भगिनी। नमस्कारः महोदय। तत्र नमस्ते। क्विप् प्रत्ययस्य लोपः भवति, तदनन्तरम् अपि धातुसंज्ञकः कथं भवति? तत् प्रत्ययलोपे प्रत्ययलक्षणम् इति तत्र हाँ प्रत्ययलोपे, प्रातिपदिक हाँ कृदन्तान्तः प्रातिपदिकम् एव भवति। न प्रातिपदिकं तु भवति एव अवश्यं, परन्तु धातु सम्यक् इत्युक्ते धातुः अस्ति किल, इट् इस् अ धातु प्लस क्विप् प्रत्ययः। क्विप् प्रत्यये कृते धातु संज्ञा विनश्यति इति कुत्रापि नोक्तम्। सो इफ यू हैव से पठ प्लस इफ यू हैव क्त प्रत्ययः, you get a final form called pathita or say gama, because I don't want to get into the idagama and so on. So the final form is gata. Now gata is not a dhatu, the dhatu was gama. सो गम इत्यस्य धातु संज्ञा अवश्यमस्ति, परन्तु गत इत्यत्र धातु संज्ञा न स्वीक्रियते। किमर्थमिति चेत् तत्र कृत् प्रत्ययान्ते अस्ति। परन्तु धातोः क्विप् प्रत्यये कृते यथा लिह इति अस्ति, वी हैव सीन इन द प्रीवियस स्लाइड, लिह इत्यत्र क्विप् प्रत्यये कृते लिह प्लस क्विप इत्यस्य कृदन्तत्वम् अवश्यमस्ति। क्विप् प्रत्ययस्य लोपे कृते पुनः तस्य कृदन्तत्वं लिह इत्यत्र अवश्यं विधीयते, परन्तु लिह इत्यस्य धातु संज्ञा तु अस्ति एव। एतदेव अस्माभिः आत्मन् इत्यस्य सन्दर्भेण अपि दृष्टं। सो आत्मन् प्लस सु इत्यत्र संबुद्धि एकवचनस्य सुप्रत्ययः इत्यत्र सुप्रत्ययस्य लोपे कृते सुप्रत्ययस्य सुबन्तत्वम् इत्युक्ते पदत्वम् आत्मन् इत्यत्र प्रयुज्यते। अतः आत्मन् इत्यस्य पदसंज्ञा अस्ति, एट द सेम टाइम आत्मन् इत्यस्य प्रातिपदिकसंज्ञा अपि अस्ति। सेम थिंग वी आर डूइंग ओवर हियर। इज दिस क्लियर और देयर अ क्वेश्चन? न न न, इदानीं क्लियर् महोदय, अस्तु धन्यवादः। अस्तु। सो तत्र धातु सम्यकस्य प्रातिपदिकस्य निर्माणं भवति। एतादृशस्य धातु सम्यकस्य प्रातिपदिकस्य अग्रे पदसंज्ञा अपि संभवति। सो थ्री संज्ञास टुगेदर, धातु प्रातिपदिका एंड पद। सो ऑल संज्ञास आर संकरः।
सो एतादृशस्य धातुसंज्ञकप्रातिपदिकस्य अग्रे पदसंज्ञा भवति चेत् कानिचन सूत्राणि सन्ति. सो कीदृशः धातुः? सो एतादृशस्य the question is who is sarvapahari. It is the krut pratyaya which is sarvapahari. Krut pratyayasya sampurna rupena lopah kritah asti. So you have dhatu plus krut pratyaya goes away, dhatuhu eva avashishyate. Any more questions? Because I am starting to speak and then there are questions, so I'll wait for a minute. Any more questions? You can raise your hand. Okay, प्रश्नाः न सन्ति. सो इदानीं धातुसंज्ञकस्य प्रातिपदिकस्य अन्तिमवर्णः मकारः अस्ति. इत्युक्ते शम इति धातुः, दम इति धातुः. अनेन प्रकारेण धातुसंज्ञकस्य प्रातिपदिकस्य अन्ते मकारः अस्ति चेत् तस्य मकारस्य पदान्ते यदा पदसंज्ञा विधीयते तदा मोनो धातोः इति सूत्रेण नकारादेशः भवति. वेरी सिंपल सूत्र. मह नः धातोः, धातोः मकारस्य नकारः भवति. सो मोनो धातोः इत्यनेन धातोः मकारस्य नकारादेशः भवति. सो प्र प्लस शम प्र प्लस शम उपशमे इत्यत्र क्विप प्रत्यय कृते सर्वापहारी प्रत्ययः संपूर्ण रूपेण लोपः भवति. प्रशाम. सो देयर इज सम प्रक्रिया हैपनिंग बट दैट यू कैन इग्नोर दैट. प्रशाम इति सिद्ध्यति. प्रशाम इत्यस्य अपि धातु संज्ञा अवश्यम अस्ति. देयर आर परिभाषास एकदेश विकृतम अनन्यवता एंड सो ऑन. लेट्स नॉट गो इन द डिटेल्स. परंतु प्रशाम इत्यस्य अपि धातु संज्ञा अस्ति, प्रातिपदिक संज्ञा अपि अस्ति. एतादृशात् प्रातिपदिकाभ्यां प्रत्यये परे इदानीं पदसंज्ञा अपि भवति. सो प्रातिपदिक संज्ञा एंड धातु संज्ञा आर इन द प्रीवियस स्टेज ओनली. लेट मी एक्चुअली गो स्लो. आदौ धातु संज्ञा अस्ति. क्विप् प्रत्ययस्य लोपे कृते धातु संज्ञया सह प्रातिपदिक संज्ञा भवति. भ्याम प्रत्यये परे धातु संज्ञा तथा च प्रातिपदिक संज्ञा इत्येताभ्यां सह पद संज्ञा विधीयते. सो प्रशाम प्लस भ्याम इत्यत्र पद संज्ञायां सत्यां मो नो धातोः धातु संज्ञकस्य पदान्तमकारस्य नकारादेशः भवति. अतः मकारस्य अग्रे नकारादेशः भवति. प्रशान् प्लस भ्याम इति रूपं सिद्ध्यति. प्रशान् प्लस भ्याम इति अंतिमं रूपं सिद्ध्यति. Can somebody tell me why is nakara not converted to anuswara? प्रशान प्लस भ्याम इत्यत्र नकारस्य अनुस्वारादेशः कथं न भवति? एनीबडी? प्रशान प्लस भ्याम इत्यत्र आर यू इवन लिस्निंग? प्रशान प्लस भ्याम इत्यत्र नकारस्य अनुस्वारादेशः कथं न प्रवर्तते? Why did I just write prashant plus bhyam is equal to prashant bhyam? सुधावल्ली जी. नमस्कारः सुधावल्ली जी, कैन यू स्पीक? नमस्कारः महोदय। हाँ, नमस्ते नमस्ते नमस्ते. अत्र प्रशान् इति पदसंज्ञा भवति. हाँ, ततः किं भवति? अनुस्वारम् अपदान्त ओन्ली नकारस्य Very good, अनुस्वारः. very good, very good. So all your previous sutras very nice. Must be on the tip of your tongue. अनुस्वारः कुत्र भवति? पदान्तमकारस्य अनुस्वारः भवति. तथा च अपदान्तमकारस्य अनुस्वारः भवति. अत्र तु पदान्तनकारः अस्ति. बिकॉज इफ इट वुड नॉट हैव बीन पदान्तमकारस्य नकारादेशः कथं स्यात्? अतः पदान्तस्य नकार अपदान्तः नकारः अस्ति. अतः अत्र पदान्तः नकारः अस्ति. अनुस्वारादेशः तु नश्चापदान्तस्य जलि, नश्च अपदान्तस्य जलि इत्यनेन अपदान्तस्य नकारस्य एव अनुस्वारः भवति. But then there is a padanta makara over here. Why we did not do the anuswara desha on prasham? You want to answer? Sudhavalli ji. अत्र किमर्थम् अनुस्वारादेशः न कृतः? अत्र तु पदान्तमकारः अस्ति. Anybody wants to raise hand? प्रशाम प्लस भ्याम इत्यत्र अनुस्वारादेशः किमर्थं न कृतः?
विद्याजी क्रमत्वात् महोदय हाँ क्रमः तत्र क्रमः सी प्राणिनिस् ब्रिलियन्स वेर इज मोनुस्वारः मोनुस्वारः इज 8323 इति वर्तते 8323 something 83 अष्टाध्यायी मोनुस्वारा is 8323 23 you are still into 82 अतः मोनो धातोः इति सूत्रस्य कृते मोनुस्वारा इति असिद्धमस्ति अतः अत्र पदान्तमकारस्य नकारादेशः एव भवति अत्र अनुस्वारः न संभवति प्लीज रिवाइज वेरी गुड प्लीज रिवाइज अदरवाइज थिंग्स आर गोइंग टू बी हार्ड एज द कोर्स प्रोसीड्स. This is not like a Sahitya. I always say this. There is a difference between learning Sahitya versus or learning Kavya versus learning grammar. When you are learning Raghuvamsha, maybe you don't understand or don't study shloka number 10 to 15. You can still study and enjoy shloka number 16, 17, 18 and so on. Each shloka is kind of separate from other. In grammar, it is not like that. If you are not clear with the previous module, it will be a complete mess when you go to the next module, and that's going to happen in more and more frequency as we go ahead. So revision is very very important. प्र प्लस दम इत्यत्र दम इत्यस्मात् क्विप् प्रत्यय कृते प्रदाम इति प्रातिपदिकं सेम प्रक्रिया प्रदाम प्लस भ्याम प्रदान प्लस भ्याम प्रदानभ्याम इति अत्र रूपं सिद्ध्यति. So this is all about mono dhatoh. The next sutram, as I mentioned, is specifically about the rephanta dhatu. So atra विद्याजी तत्र प्रशान् इति प्रातिपदिकं नास्ति परन्तु अप्रशान् इति नश्चवि किमर्थम् अप्रशान् इति उक्तमासीत् तत्र पदसंज्ञा इत्यनेन वा नश्चव्य तत्र प्रशाम् इत्येव प्रातिपदिकं किल तत्र न प्रशान् इति प्रातिपदिकं प्रशान् इत्यपि प्रातिपदिकरूपेण एव स्वीक्रियते परन्तु नश्चव्य प्रशान् इत्यत्र विल सी व्हाट एग्जांपल वी आर कोटिंग. सो प्रशान् इत्यस्य अस्माभिः उदाहरणं किं दत्तमस्ति तत् पश्यामः. हाँ प्र उपसर्गा शम धातोः क्विप् प्रत्यय कृते प्रशाम् इति प्रातिपदिकं सिद्ध्यति तस्य प्रथम एकवचनं प्रशान् इति नकारान्तं जायते. सो दैट प्रथमा एकवचनम इज नकारान्त because if you add a su pratyaya over here that is also padasamyaka. So prashan so prashama plus su pratyasya lope कृते प्रशाम् इत्यस्य पदसंज्ञायाम् अग्रे प्रशान् इति पदं सिद्ध्यति. प्रशान् इति मोनो धातु इति नकारे कृते that prashan cannot be used is the so basically the that prashan इत्यस्य विषये नश्चव्य प्रशान् इति सूत्रं न प्रवर्तते. सो प्रशान् प्लस तनोति इत्यत्र प्रशान् तनोति इत्येव अन्तिमं रूपं सिद्ध्यति ऋत्वं न भवति. धन्यवादः. Any further questions? So basically this is all about the makaranta dhatu. So let's recap. तत्र धातुः अस्ति तस्य प्रातिपदिक संज्ञा अस्ति क्विप् प्रत्ययस्य लोपे कृते क्विप् और एनी अदर सर्वापहारी प्रत्ययः कश्चन भवेत् तस्य लोपे कृते तत्र प्रातिपदिक संज्ञा भवति अग्रे भ्यां भिस् भ्यस् प्रत्यये परे पद संज्ञा भवति. All this discussion was in the previous case for the makaranta dhatu. इदानीं रेफान्त धातोः विषये पश्यामः. धातोः अन्ते रेफः अस्ति चेत् किं भवति उपधा इक् वर्णस्य दीर्घादेशः भवति. So understand the examples are little complex. गृ निगरणे to swallow इति धातुः तत्र क्विप् प्रत्यये कृते गिर् इति प्रातिपदिकं सिद्ध्यति. गिर् इत्यस्मात् प्रातिपदिकात् भ्याम् इति प्रत्यये कृते गिर् प्लस भ्याम् इत्यत्र रेफान्तः धातुः तस्य उपधायाम् इत्युक्ते रेफान्त धातोः उपधायां यः इक् वर्णः विद्यते इक् इत्युक्ते इ उ रु लु यः इक् वर्णः विद्यते तस्य इक् वर्णस्य दीर्घादेशे कृते गीर्भ्याम् इति रूपं भवति. एवमेव पुरु इति धातुः तत्र क्विप् प्रत्यये कृते पुर् इति शब्दः भवति. गिर् इत्युक्ते वाणी वाचा पुर् इत्युक्ते नगरी नगरम्. सो पुर् इति शब्दः भवति. दैट इज आल्सो धातु सम्यक प्लस प्रातिपदिक सम्यक. तस्मात् भिस् प्रत्यये कृते उपधा इक् वर्णस्य अत्र उकारः अस्ति तस्य दीर्घादेशे कृते पूर् भिस् पूर्भिः इति रूपं सिद्ध्यति. One more very beautiful example. आ उपसर्गः शास इति धातुः क्विप् प्रत्यये कृते आशिस्. Most of you know this word. सकारान्त स्त्रीलिंग शब्दः आशिस् और आशिष.
usually taken as shakarant also. So ashis iti shabdah siddhyati. Idam api dhatu samyakam pratipadikam. अत्र आशिस् इत्यस्य माभ्याम् इति प्रत्यये कृते किमस्ति आदौ दिस् इस् नॉट अ रेफान्त धातु अयं सकारान्त धातुः परन्तु अत्र पदसंज्ञा अस्ति सी द एलिगेन्स् पदसंज्ञायां सत्यां ससजुषोरुः इति ऋत्वे कृते आशिर् प्लस् भ्याम् इदानीं तत्र आशिर् इत्यत्र रेफान्तत्वं स्वीकृत्य उपधायाः इक् वर्णस्य दीर्घादेशे कृते आशीर्भ्याम् इति रूपं भवति अनेन प्रकारेण I think there is ashis word in our list and you have to derive it in as a part of today's abhyasa pustaka puranam. So ashirbhyam iti atra rupam bhavati. अनेन प्रकारेण सूत्रद्वयं मोनो धातोः पदान्त मकारस्य नकारादेशः and र्वोपधायाः दीर्घाइकः रेफान्त धातोः उपधा इक् वर्णस्य दीर्घः अनेन प्रकारेण इदं सूत्रद्वयम् अस्ति पश्यामः. So we have मोनो धातोः मस्य नकारादेशः स्यात् पदान्ते. सो मकारस्य धातोः अन्तिम मकारस्य सो धातोः मस्य नः स्यात् पदान्ते पदसंज्ञकस्य मकारान्त धातोः अन्तिम मकारस्य नकारादेशः भवति. यथा प्रशाम इति अस्ति तत्र भ्याम इति प्रत्यये कृते प्रशाम इत्यस्य प्रशान्भ्याम इति भवति. प्रशाम प्लस सु सप्तमी बहुवचनं तत्र प्रशान प्लस सु इति कृते नश्च इति वैकल्पिकधुडागमे खरिच इति चर्त्वे प्रशान्त सु पक्षे प्रशान्सु इति अपि भवति. Now you will understand how these nashcha and kharicha and so on are suddenly popping up and how careful you should be while doing the prakriyas. It's just not prasham plus su mono dhatoh prashant plus su prashansu is not as simple as that. There is also a possibility of nashcha vaikalpika dhudagamaha prashandh su kharicheti chartve prashant su iti rupam siddhyati. So that was the first sutram. Sutras are very easy, no shastra, nothing. The second one is rvo upadhayaha dirghaha ikaha rephavantasya. There is a r and v, rvoho. So rephavantasya dhatoho upadhayaha ikaha ityukte upadhayaha ik varnasya padante dirghaha syat. So the sutram is about rephant dhatu and vakaranta dhatu, but there are no vakaranta dhatus that will remain vakaranta till this sutram. So there are vakaranta dhatus like diva and so on, but there is a different prakriya that happens in those cases and you will not see a vakaranta dhatu till you reach 8 to 86 in Tripadi. So that va in this sutram is pretty useless. I'll talk about in a minute why it is kept. But the only place where this sutram is applicable is rephanta dhatu. अतः रेफान्त धातोः उपधायाः इकः पदान्ते दीर्घः स्यात्. सो पदसंज्ञकस्य रेफान्त धातोः उपधा इक् वर्णस्य दीर्घः भवति. गिर् इति रेफान्त धातुः. सो वी स्टार्ट विथ ग्रू प्लस क्विप, परन्तु सः भिन्नः विषयः. तत्र रेफान्त धातुः गिर् इति अस्ति इत्येव पर्याप्तं. गिर् प्लस भ्याम् इत्यत्र गीर्भ्याम् इति भवति. एवमेव सजुष् इति शब्दः अस्ति. ससजुषोरुः इति पदान्ते ऋत्वे कृते सजुर्भ्याम्. सो सजुष् इत्यत्रापि जुष इति धातोः तत्र प्रयोगः कृतः अस्ति. अतः अयमपि धातुसंज्ञकः शब्दः. तत्र सजुष् प्लस् भ्याम् इत्यत्र षकारस्य सजुषोरुः इति ऋत्वे कृते सजुर्भ्याम् इत्यत्रापि रेफान्त धातोः पदसंज्ञायां सत्याम् उपधा इक् वर्णस्य दीर्घे कृते सजूर्भ्याम् इति सिद्ध्यति. Let's read this विशेष. यद्यपि अस्मिन् सूत्रे वकारान्त धातोः अपि निर्देशः अस्ति तथापि पदसंज्ञकः वकारान्त धातुः न संभवति. यतोहि क्विप् प्रत्यये परे धात्वन्त वकारस्य ऊठ् इति आदेशः भवति. So this part is only for your information. We are not learning that. But what happens is when there is a vakaranta dhatu and there is a quip pratyaya, the quip pratyaya will go away. It is sarvapahari, but it will also change that vakara to ukara, dirgha ukara, and therefore you will not get an terminal vakara till you reach this sutram rvo upadhaya dirghaikah. Therefore atra vakarasya udaharanani न दीयन्ते.
तर्हि अत्र अस्मिन् सूत्रे वकारः किमर्थं स्थापितः इति चेत् काशिकाकारः वदति वकारग्रहणम् उत्तरार्थम् इत्युक्ते इवन दो 8 to 66 र्वोपधाय 56. No, what was the number? I forgot. 86. 8 to 86 र्वो. Arre, what is happening? What numbering I'm doing here? Uh, 76. Let's fix this slide. This is 8 to 76 र्वोपधायः दीर्घायिका. हाँ, सो 8 to 76 र्वोपधाया दीर्घायिका इत्यत्र सः वकारः न प्रयुज्यते, परन्तु अग्रिमं सूत्रं हलि च, वी आर नॉट स्टडिंग इट राइट नाउ, हलि च इत्यत्र अस्य वकारस्य उपयोगः अस्ति. अतः अत्र काशिकाकारः वदति वकारग्रहणम् उत्तरार्थम् अयं वकारः अग्रिमसूत्रार्थः स्थापितः अस्ति. But then why put it here? Why not put it in the next sutra directly? So there is no answer to that. Whatever Acharya has done has already been done and we are just justifying it. Parantu vakarasya sandarbhena atra udaharanani na vidyante. So that's about the rvo upadhayah dirghayikah. Any questions? We are done with everything else except for two important topics. One is a shatvam and other is anatvam. So probably 10 minutes, 15 minutes for each. We should be able to finish in half an hour. Any questions on the material that has been taught so far? Astu. Agre gacchamaha. So two topics are remaining, shatvam and anatvam. Shatvam kutra bhavati? Saptami bahuvachanasya rupe shatvam bhavati. Rameshu, munishu, sadhushu, and so on. Other places are also there where the shatvam is seen. Sarva iti shabdasya shashti bahuvachane. Sarvesham, अन्येषाम, केषाम, येषाम, तेषाम तत्रापि षत्वं भवति. केषुचन अन्येषु स्थलेषु अपि षत्वं प्रवर्तते. And then you have णत्वं like रामेण or रामाणाम or गिरीणाम and so on. So षष्ठी बहुवचनम, तृतीया एकवचनम. Even in the Napumsakalinga you have vari, varini, varini. So prathama dvivachan bahuvachan. Even tritiya onwards varina, varine, varinaha, varini, varinoho. So many cases anatva also happens. So shatvam तथा णत्वम इति त्रिपाद्यां विद्यमानौ द्वौ मुख्यौ विषयौ. इदानीं shatvam is in 8.3 अपदान्तस्य मूर्धन्यः and अणत्वम is in 8.4. अतः इदानीं षत्वस्य सन्दर्भेण चिन्तनं कुर्मः. किं नाम षत्वं? Listen to this carefully. This might be new to many of you. ईण वर्णात् परस्य क वर्गीय वर्णात् वा परस्य सकारस्य षकारादेशः भवति. ईण वर्णात् परस्य, ईण इत्यत्र अकारः आकारः नास्ति. यू स्टार्ट फ्रॉम द इकार. सो इ ऊण ऋ लुक ए ओंग ऐ औच ह यवरट लण. सो दैट परणकारः. सो ऑल द स्वराज एक्सेप्ट अ एंड आ, देन ह and antasthaha ya var ल इत्येतेषां सर्वेषां मिलित्वा इण इति प्रत्याहारेण निर्देशः भवति. अस्मात् इण वर्णात् परस्य तथा च क वर्गीय वर्णात् परस्य सकारस्य षकारादेशः भवति. सो मुनिसु, मुनि प्लस सप्तमी बहुवचनं सु प्रत्ययः, मुनिसु इत्यत्र इण वर्णः अस्ति, इकारः अस्ति. तस्मात् परस्य सकारस्य षकारादेशः भवति, मुनिषु इति भवति. यदि इण वर्णः नास्ति, अकारः नो चेत् आकारः अस्ति, तर्हि तत्र षत्वं न भवति. यथा मालासु इत्यत्र षत्वं न भवति. आत्मसु, आत्मन प्लस सु इत्यत्र नकारस्य लोपे कृते, पदसंज्ञायां सप्त्यां नलोप प्रातिपदिकान्तस्य इति नकारस्य लोपे कृते आत्म प्लस सु और राजन प्लस सु राजसु तत्र अकारः अस्ति, तत्र अपि सकारस्य षत्वं न भवति. परंतु इण वर्णः अस्ति चेत् सकारस्य षत्वं भवति. सो मुनिषु, साधुषु, पितृषु एंड सो ऑन. क वर्गीयः वर्णः अस्ति, वाच इति प्रातिपदिकं, तस्य चोः कुः इति कुत्वे कृते वाक् इति स्थिते
वाक्षु क वर्णात् परस्य सकारस्य अपि षकारादेशः भवति वाक्षु इति भवति. As I mentioned, this particular entire Shatva Prakaranam starts from 8355 अपादान्तस्य मूर्धन्यः पादस्य परिसमाप्ति पर्यन्तम अविद्यमानस्य पदान्ते अविद्यमानस्य वर्णस्य मूर्धन्यादेशः. मूर्धन्य इत्युक्ते षकारः. So अपदान्त sakarasya shakaradesha bhavati. A bunch of sutras are there. The only sutram that we are going to study is this one, 8359 adesha pratyayoho. So tatra अपदान्तस्य मूर्धन्यः इत्यस्मिन् अधिकारे 8355 इत्यस्मात् 83119 इति यावत्सु सूत्रेषु शकारः तथा च ढकारः. As I mentioned earlier, in some cases there is a ढकार that is also given as an adesha, only in some remote tinganta prakriya cases. So we'll keep that aside. For now, it is mainly sakara getting converted to shakara. Atra अपदान्तस्य मूर्धन्यः इति अधिकारः. अस्मिन् अधिकारे अस्माभिः अध्येतव्यं सूत्रम् आदेश प्रत्ययोः इति इण वर्णात् परस्य क वर्गीय वर्णात् वा परस्य. And now understand this is the most complex bit of today's class. कीदृशस्य सकारस्य शकारादेशः भवति. So you have, it's not any random sakara that is getting converted to shakara. Not every sakara becomes shakara. Only specific sakaras are converted to shakaras. What sakaras? So first of all, इन वर्णात् परः भवेत्, क वर्गीय वर्णात् परः भवेत्, अपदान्तः भवेत्. All these are okay. Along with that, it must be belonging to a pratyaya. कस्यचन प्रत्ययस्य अवयवरूपेण विद्यमानस्य सकारस्य शकारादेशः भवति. The actual condition in the sutram is actually more complex. There are actually two conditions put over here. That sakara which you want to convert to shakara must be an adesha. The entire sakara, not sa plus a, just the sakara must be generated from an adesha. Adesha of something, we don't need to worry about it. That entire sakara must be generated as an adesha. Only then it will get converted to shakara. Or, so it's two cases, either and or. So either that sakara must be generated as an adesha, or that sakara must belong to a pratyaya. So if it is belonging to a pratyaya, adesha part may be ignored. And if it is generated from the adesha, pratyaya part may be ignored. So two conditions are given. Even if one condition is satisfied, sa will be converted to sha. So if that sakara is created from adesha of something, then that sakara will be converted to shakara. The examples of adesha are all seen in Tiganta Prakaranam, Tiganta Prakriya and Krudanta Prakriya. So we will not talk about that right now. The only thing that matters in the Subanta Prakriya is the pratyaya sakara. So for example, supa iti pratyaya asti, that is saptami bahochanam. Or in case of sarvanama words, there is a sama pratyaya, which is the shashti bahochanam. एतेषां प्रत्ययानां यः सकारः तस्य सकारस्य अत्र शकारादेशः भवति. So आदेश part will keep it completely aside. We will not talk about it. केवलं प्रत्ययस्य सन्दर्भेण वदामः. अतः इण वर्णात् परस्य क वर्गीय वर्णात् वा परस्य प्रत्ययस्य अवयवरूपेण विद्यमानस्य सकारस्य. So प्रत्ययस्य अवयवः, the sa itself may not be pratyaya. Unlike adesha, in case of adesha, I said that sa exactly must be an adesha. Su, si, that cannot be adeshas. Exactly sa must be adesha. But here, in case of pratyaya, it is not necessary sa specifically must be pratyaya, because there is no pratyaya called sa. Parantu pratyasya avayavaha tatra sakarah bhave. So sup iti pratyasya avayavaha sakarah asti. No chet sam iti pratyasya avayavaha sakarah asti. अनेन प्रकारेण प्रत्ययस्य अवयवः तत्र सकारः भवेत्. इण् वर्णात् परस्य क वर्गीय वर्णात् वा परस्य प्रत्ययस्य अवयवस्य अपदान्त सकारस्य शकारादेशः भवति. All the examples only will pertain to the sup pratyaya saptami bahochanam and the sam pratyaya. There are other examples also. I am going to show it in a minute.
But the direct examples that you can see over here are specifically for muni plus super. Muni plus su becomes munishu. Similarly, sarvesham iti anyad udaharanam asti. Now comes one more complex thing. So this is the only complex part that's going on. Now comes one more complex thing. So if there is a vyavadhana, like you know in the natvam, right? Nakarasya nakaradeshah bhavati, kada bhavati rephat parasya nakarasya nakaradeshah bhavati. So you have r, and then that r causes the n getting converted to n. But then you also know that tatra rephasya tatha cha nakarasya madhye vyavadhanam bhavitum arhati. So you have that अट वर्णास और क वर्गीय वर्णास प वर्णास तेषां व्यवधानं भवितुम् अर्हति। अतएव रामेण इत्यत्र नकारस्य णत्वं किमर्थं भवति? र अस्ति, परन्तु तस्मादनन्तरं कतिपयानां वर्णानां व्यवधानम् अस्ति। आकारस्य व्यवधानम् अस्ति, सो रा, मकारस्य व्यवधानम् अस्ति, एकारस्य व्यवधानम् अस्ति, and then there is that nakara which is getting converted to nakara. सो अत्र बहूनां वर्णानां व्यवधानम् अस्ति, परन्तु तथापि अत्र णत्वं भवति। अनेनैव प्रकारेण अत्र षत्वस्य सन्दर्भेण अपि व्यवधानम् अनुमन्यते। One vyavadhana is certain vyavadhana is acceptable, but the very important rule is that there must be ekasya varnasya vyavadhanam. Unlike that anatvam, where you can have multiple letters, all must be from that set. But as long as letters are in that set, you can have 20 letters also, nobody cares. परंतु अत्र तादृशं नास्ति। अत्र कश्चन वर्णसमूहः दत्तः अस्ति, तस्मिन् वर्णसमूहे ये वर्णाः विद्यन्ते तेभ्यः एकस्य, ओन्ली वन, यू कैनॉट हैव टू व्यवधानस्, एकस्य व्यवधानम् अस्ति चेदपि षकारादेशः संभवति। सो व्हाट इज दैट पर्टिकुलर सेट? The set is a little actually very small. You have an anuswara made up of numagama. So anuswara can be made up of makara as well as nakara. Monuswara nashyapadantasya jali. Parantu numagama krutah anuswarah anumanyate. Makara krutah anuswarah na anumanyate. Numagama krutah anuswarah or visargaha or sharvarnaha. So sh and sa. एतेषां व्यवधानम् अस्ति एकस्य. So 5 entities are there. नुमागमकृतः अनुस्वारः, विसर्गः तथा च शर्वर्णः। एतेभ्यः एकस्य व्यवधानम् अस्ति चेद अपि अयं षकारादेशः अवश्यं विधीयते. So here is an example. Gir. So we have seen that gir word. Gir plus sup इत्यत्र वोपधायाः दीर्घायिका इति दीर्घे कृते गीर प्लस सुप इति स्थिते su. So supa is essentially su. So gir plus su, there is an ikar. So in a letter is there. After that, so dirgha ikara, in a letter is there. After that, there is a vyavadhana of repha. So r is in the no what? Wait. What is gir issue? I am confused. One second. सप्तमी बहुवचन गीर्षु. Is आदेश प्रत्यय written over here? So गीर plus सु नुम विसर्जनीय शशर विवाह. विद्या भगिनी, you want to you want to say something? साक्षात् ईण इति भाति तत्र रेफ. करेक्ट. रेफः इण् प्रत्याहार एव अस्ति. सत्यं. Sorry, my mistake. Correct. So gear. So simple things are certainly sometimes get confused. So gear. Give me 1 minute. Okay. So kimasti atra gir plus super ityatra gir. So this example is actually wrong. It should be in the previous case. So gir plus super ityatra rephaha sakshat in varnaha asti. So gir in varne
सर्वे स्वराः ह य व र, so that r is directly in that in pratyahara. Thank you very much. So gir plus su ityatra re sakarasya shakaradeshe krute girishu iti bhavati. So this example should not be over here. The example should be in the previous one because it is directly adesha pratyayo. Let's fix this right away. There's some problem with my computer right now. Give me 1 second. It's not working. So this is a good example. Okay. So let's now see the examples of this particular numagama krutaha, anuswaraha, and so on, these particular cases. So we have धनुष इति शब्दः, धनुष प्लस जस, धनुष इति सकारान्त नपुंसकलिंग शब्दः, तस्य प्रथमा बहुवचने धनुष प्लस जस, धनुष प्लस शी, जसः शी, शकार गोज, धनुष प्लस ई, numagama happens, dhanun plus sa plus e, so you have numagama sahitam rupam dhanunsi. That na becomes anuswara by nashapadantesya jhali, and now because you have an anuswara, ईण वर्णः इत्युक्ते उकारः अस्ति, तस्माद् उकारात् अनन्तरं नुमागमकृतः अनुस्वारः अस्ति, तत्र सकारे परे षकाराद्, तत्र अग्रे सकारः, अत्र षकारादेशे कृते धनुंषि इति रूपं भवति. अदर एग्जाम्पल, धनुष इति शब्दस्य सप्तमी बहुवचनं सुप इत्यत्र धनुष प्लस सुप इत्यत्र स इत्यस्य ऋत्वे कृते, स इत्यस्य ऋत्वे विसर्गे कृते धनुः प्लस सु वा शरि इत्यनेन विसर्गः एव तादृशः तिष्ठति. सो इदानीं विसर्गादनन्तरं सकारस्य षकारादेशः भवति. सो धनुषु. And then finally, dhanus plus su, tasyam eva prakriyayam, dhanus plus su ityatra visargadeshe krute, vashari ityanena pakshike sakaradeshe krute, dhanus su. So now you have the vyavadhana of sakara. Ukara is always there, which is the inner letter. Tadanantaram sakarasya vyavadhanam asti, sakarasya vyavadhane api dhanus shu, shtutve krute, dhanush shu iti atra rupam siddhyati. So that's the sutram adesha pratyayoho इण कवर्गाभ्याम परस्य अपदान्तस्य प्रत्यय अवयव आदेशः प्रत्ययस्य अवयवः च यः सकारः तस्य मूर्धन्यादेशः स्यात्. So adesha we will keep aside, but the sutrartha is इण वर्णात् कवर्गीय वर्णात् वा परस्य आदेश रूपस्य अपदान्त सकारस्य प्रत्यय अवयवस्य च अपदान्त सकारस्य षकारादेशः भवति. अयं षकारादेशः तदा अपि भवति यदा इण वर्णात् नो चेत् क वर्गीय वर्णादनन्तरं नुम् निर्मितः अनुस्वारः अस्ति, विसर्गः अस्ति, तथा च शर् वर्णः इत्युक्ते श श स इत्येतेषु कश्चन एकवर्णः एकवारम् एव व्यवधानरूपेण विद्यते. सो मुनिषु अत्र इण वर्णात् परस्य प्रत्यावयवस्य अपदान्त शकारस्य डायरेक्ट इन वर्णात् परस्य, गीर्षु इत्यापि डायरेक्ट इन वर्णात् परस्य. आई डोंट नो व्हाई आई रोट शर वर्णस्य व्यवधाने. सो इन वर्णात्, लेट्स राइट दिस क्लियरली, रेफात् परस्य. सो इन वर्णात् रेफात् परस्य प्रत्यावयवस्य अपदान्त शकारस्य सकारस्य षत्वं भवति. So that's the girshu. Dik plus su becomes dikshu. Kakarat parasya. So direct again in varnat parasya. And then dhanuhu plus shu. Visargasya vyavadhane bhavati. Sarve plus sam. Atrapi in varnat parasya. Sarve sham. So all these examples I have already quoted. Atra eteshu udharaneshu. Atra shatvam krutam asti. आदेशः इत्यस्य उदाहरणं सुबन्तेषु न लभ्यते, अतः तत् इदानीं न पश्यामः. And then there is this optional of self-study. So there is a very beautiful asiddhatva that operates in the context of Shatvam, completely optional. Those of you who are interested can read this. Any questions about Shatvam? If not, we will take Anatvam and we'll stop. Okay, Agre Gachama. Natvam is actually easy. Most of you already know Natvam very well, even though you probably don't know the sutras. So रेफात् षकारात् वा परस्य नकारस्य नत्वं भवति. रामेण becomes रामेण. रेफात् परस्य नकारस्य नो च षकारात् परस्य नकारस्य व्यवधानमस्ति चेदपि नत्वं तत्र भवति. अष्टाध्यायीं पश्यामश्चेत् तत्र 841
इत्यतः 8439 इति सर्वं णत्वप्रकरणमस्ति. इट् आल् द वे स्टार्ट्स् इन् द फोर्थ पाद. सो 841 इत्यस्मात् आरभ्य 8439, a total of 39 sutras are fundamentally the णत्वप्रकरणम्. अस्य णत्वप्रकरणस्य त्रयः विभागाः सन्ति. द णत्वप्रकरणम् इस् क्लासिफाइड इन्टू 3 ग्रुप्स. के विभागाः? तत्र प्रथमं द्वितीयं च सूत्रं रसाभ्यां नोणसमानपदे तथा च अट्कुप्वाङ्नुं व्यवायेपि इति द्वाभ्यां सूत्राभ्याम् एकस्मिन् पदे विद्यमानस्य नकारस्य णत्वं भवति. एकस्मिन् पदे इत्युक्ते यस्मिन् पदे रेफः अस्ति तस्मिन् एव पदे नकारः स्यात्, तस्य नकारस्य णत्वं भवति. तदर्थं सूत्रद्वयं प्रयुज्यते. यथा रामेण इत्यत्र रामेण इति मूलरूपेण स्थितिः, तत्र रामेण इति पदं, तत्र तस्मिन् एव पदे र इति अस्ति, तस्मिन् एव पदे न इति अस्ति. एकस्मिन् एव पदे, and by pada over here we mean suptingantam padam, not the swadishva sarvanama sthane padam. That's not the pada that is being told over here. Samana pade ityukte samana shabde इति अर्थः, समान सुबन्ते नो च समान तिङन्ते इति अर्थः अस्ति. दट् इस् व्याख्यानादेव स्पष्टं. परन्तु अत्र रामेण इत्यत्र एकस्मिन् एव पदे नकारः तथा च रेफः, तस्य तत्र णत्वं भवति. अनेन प्रकारेण एकस्मिन् पदे यत्र नकारः तथा रेफः नो चेत् नकारः तथा षकारः वर्तते, तत्र अस्य नकारस्य णत्वार्थं सूत्रद्वयं प्रयुज्यते. 841 रसाभ्यां नोणसमानपदे and 842 अट्कुप्वाङ्नुं व्यवायेपि. Starting from 843 all the way up to 8433. So starting from 843 all the way up to 8433, एतेषु सर्वेषु सूत्रेषु एकस्मिन् पदे विद्यमानेन रेफेण इत्युक्ते पूर्वपदे विद्यमानेन रेफेण द्वितीये पदे परस्मिन् पदे विद्यमानस्य नकारस्य णत्वं कथं भवति तस्य नियमाः उक्ताः सन्ति. So in all the cases where you see a natvam happening in a samastapad, Ramayana, actually padadvayam asti. Rama iti ekam padam, ayana iti aparam padam. Rama plus ayana ityatra पूर्वस्मिन् पदे र विद्यते, अग्रिमे पदे न विद्यते. पूर्वस्मिन् पदे विद्यमानस्य रेफस्य प्रभावेण अग्रिमपदे विद्यमानस्य नकारस्य णत्वं भवति रामायण. तत्र 843 इत्यस्मात् 8433 इत्येतेषु सूत्रेषु उक्तः कश्चन नियमः प्रयुक्तः अस्ति. So if you see the sutram 843, it starts by saying purva padat. So it is clearly saying purva pade yatra nakar रेफः नो चेत् षकारः अस्ति, तत्र द्वितीये पदे परस्मिन् पदे कथं णत्वं भवति तस्य नियमाः 843 onwards 8433 इति पर्यन्तम् उक्ताः सन्ति. And then starting from 8434 you have this न at the beginning. So केचन निषेधस्य नियमाः सन्ति. णत्वं कुत्र न प्रवर्तते. यथा रामान इति द्वितीया बहुवचनस्य रूपम् अस्ति. वस्तुतः तत्र पदान्त नकारः अस्ति, रेफः अपि अस्ति, परन्तु रामाण इति रूपं न भवति, रामान इति भवति. अत्र निषेधः अस्ति. सो इफ यू सी एट द बॉटम ऑफ द स्क्रीन 8437 पदान्तस्य कः अर्थः? पदान्त नकारस्य णत्वं न भवति. अतएव अचरन् रामान् इत्यत्र नकारस्य णत्वं न संभवति. So these are the nishedha sutras. Anena prakarena atra णत्व प्रकरणस्य त्रयः विभागाः महर्षिभिः कृताः वर्तन्ते. So 841 to 8439 इत्यत्र णत्व प्रकरणं, तत्र 841 and 842 इत्यत्र एकस्मिन् पदे जायमानस्य णत्वस्य नियमः, 843 इत्यस्मात् 8433 इत्यत्र पदान्तरे जायस्य णत्वस्य नियमः, 8434 इत्यस्मात् 8439 इत्यत्र णत्वस्य निषेधः. We are going to learn only 3 sutras. We are going to learn 841 and 842 both, and we are going to learn one Nishedha Sutra, that's 8437 Padantasya.
Sutras are very simple. Probably most of you might have heard it. रसाभ्याम नोण समान पदे रेफात् शकारात् वा परस्य तस्मिन् एव पदे विद्यमानस्य नकारस्य णत्वं भवति. सो दिस सूत्रम रसाभ्याम इत्युक्ते रेफात् शकारात् वा परस्य नः षष्ठी एकवचनं नकारस्य णः प्रथमा एकवचनं णकारादेशः भवति समानपदे. This sutram is to be used only when you have immediate proximity of r and n, because rashabhyam panchami asti अव्यवहितं पूर्वनिमित्तम् अपेक्षते. अतः अत्र व्यवधानं किमपि भवितुं नार्हति. रेफात् अनन्तरं साक्षात् नकारः अस्ति, नो चेत् शकारात् अनन्तरं साक्षात् नकारः अस्ति चेत् तस्य णत्वं भवति. So examples are very limited. चतुर्नाम इत्यत्र चतुर्णाम इति भवति. रेफात् अनन्तरं नकारस्य णत्वं भवति. पुष्णा, सो पूष्णा इति तृतीया एकवचनं. पूषन् इत्युक्ते सूर्यः, तस्य तृतीया एकवचनं पूष्णा. तत्र शकारात् परस्य नकारस्य पूष्णा णत्वे कृते पूष्णा इति भवति. अनेन प्रकारेण रसाभ्यां नोण समानपदे इत्यनेन नकारस्य इत्युक्ते रेफात् नो चेत् शकारात् साक्षात् अनन्तरं विद्यमानस्य अव्यवहितरूपेण अनन्तरं विद्यमानस्य नकारस्य णकारादेशः भवति. अग्रिमसूत्रेण व्यवधानस्य सन्दर्भेण नियमः उक्तः अस्ति. अट् कुप्वाङ् नुं व्यवायेपि रेफात् शकारात् वा परस्य तस्मिन् एव पदे विद्यमानस्य नकारस्य अट् वर्णः अयुण् रुलुक् एयोम् अयौच् हयवरट् अट् वर्णः इत्युक्ते सर्वे स्वराः ह य व र, ल नास्ति, ह य व र. अट् वर्णः क वर्गीय वर्णः क ख ग घ ङ, प वर्गीय वर्णः प फ ब भ म, and ang and anuswara can be kept aside. We will not need it in our course right now. So at ka varge pa varge tesham vyavadhane api णत्वं bhavati. Most of you, I mean all of you are expected to know this rule even if you don't know the sutram. So today I am teaching you the sutram. अत्र बहूनां व्यवधानम् अपि अनुमन्यते. तत्र षत्वस्य सन्दर्भेण कथमस्ति, एकस्यैव वर्णस्य व्यवधानं, परन्तु अत्र तादृशं नास्ति. बहूनाम् अपि व्यवधानम् अत्र अवश्यम् अनुमन्यते. सो पुष्पाणि इत्यत्र षकारादनन्तरं पकारस्य व्यवधानमस्ति, सो दैट्स् द प वर्ग. आकारस्य अपि व्यवधानमस्ति, सो दैट्स् द अट्, तो पुष्पाणि इति भवति. एवमेव रामानाम् इत्यत्र रामाणाम् इति भवति. And the final sutram padantasya, atra padanta nakarasya णत्वं निषिध्यते. अयं इदं निषेधसूत्रम्. अतः रामान् नो चेत् हे ब्रह्मन् हे पूषन् इत्यत्र नकारस्य णत्वं न भवति. पूर्णिमाजी तत्र महोदय शकार तत्र हलन्तं खलु, तत्र अकारः नास्ति खलु. पूषन्, पूषन् शकार हियर् न पुष्णा पूर्वं महोदय पूषन् अनन्तरम् अकारः नास्ति. पूषन् इति पूषन् इति पूष न इति शब्दः. इट् विल् बि देयर इन द शब्द. अकारः व्यवधाने अस्ति खलु. न न न तत् न न न न sorry, what are you asking? Are you asking is pushan a valid word? नो नो, शकारात् अनन्तरम् अकारः अस्ति वा न? अस्ति अस्ति. हा न न तत्र किं भवति, पूषन् इत्यस्मात् प्रातिपदिका टा प्रत्यये कृते अकारस्य लोपे कृते पूष्णा इति भवति. अस्मिन् स्थले इदानीं 841 इति प्रवर्तते. सो पूष्णा हैपेंस बिकॉज ऑफ द भ संज्ञा. वी आर गोइंग टू लर्न इट. सो पूषन् इत्यत्र टा प्रत्यये कृते पूषन् इत्यस्य भ संज्ञा अस्ति. भ संज्ञायां सत्याम् अल्लोपो नः इति भाधिकारे विद्यमानेन सूत्रेण अकारस्य लोपे कृते पू श हाफ न हाफ एंड आ इति भवति. वर्णमेलनं कृत्वा पूष्णा इति भवति. इदानीं किमस्ति, शकारात् अव्यवहितरूपेण अनन्तरं नकारः अस्ति, तस्य णत्वं भवति. क्लियर नॉट क्लियर? So in the original pratipadika form it is correct, but we are not doing the natvam in the pratipadika form. Where we are doing the natvam, at that step there is a avyavahita paratu purvatvam. Okay, probably 5-7 more minutes. Just the sutras are to be discussed, but the meaning is all explained. So probably 1 minute for each slide. So rashabhyam nona samanapade एकपदस्थाभ्याम रेफशकाराभ्याम परस्य नस्य णः स्यात्
सो पदे विद्यमानात् रेफात् शकारात् वा परस्य नकारस्य नकारादेशः भवति। अत्र रेफात् शकारात् अव्यवहितपरः नकारः स्यात्। व्यवहित मीन्स देयर इज सम इंटरवेंशन, अव्यवहित मीन्स देयर इज नथिंग इन बिटवीन, सो अव्यवहितपरः नकारः स्यात्। सो चतुर प्लस आम नुडागमे कृते चतुर प्लस नाम रेफात् अनन्तरं नकारः अस्ति चतुर्नाम। Similarly, Pushan plus Nge, earlier I showed Tritiya Ekvachanam, now I am showing Chaturthi Ekvachanam. Pushan plus Nge, Pushan plus A, Akarasya lope कृते Pushna plus A, Pushne, Pushne, iti rupam siddhyati. This Vishesha we can keep it aside. I'll come to this question in a minute. Let me just quickly finish the slides. Now this is another point that I mentioned. Atra samana pade ityasya arthah samane subante nochet samane tingante iti eva svikartavyah. So what does it mean? It means that swadishva sarvanama sthane and so on are not to be taken. So vasudasya dvau arthau. Samase purvottara padayoho vishe idam sutram na pravartate. आफ्टर डूइंग समास ऑल्सो राम नाम इति पूर्ण रूपेण एकं पदमस्ति इति वक्तुं न शक्यते। तत्र पदद्वयम् तत्र अन्तः विद्यते, अतः राम नाम गान्धर्वगान इत्यादिषु अस्य सूत्रस्य प्रयोगः न भवति। एंड द स्वादिश्व सर्वनाम स्थाने सूत्रस्य संदर्भेण अपि अत्र चिन्तनं न करणीयम्। सो चतुर प्लस नाम इत्यत्र वस्तुतः चतुर इति स्वादिश्व सर्वनाम स्थाने इत्यनेन पदसंज्ञकम् अस्ति। सो इन दैट वे ऑफ थिंकिंग चतुर इज अ डिफरेंट पद, but naam is not a different pada, so it's not like two separate padas. Chatur plus naam is a single pada, atra chatur ityasya padatvam na chintaniyam. And then there is a vartikam. Again, most of you know this. Even if you don't know the vartika, you know the meaning. Ru varnat api nasya natvam vacham. So ironically, Panini Maharshi designed such a beautiful Ashtadhyayi, but he forgot a crucial point. Just like repha and shakara, ru varnat anantaram नकारस्य अपि नत्वं भवति। यत् रुकारात् ह्रस्व नो चेत् दीर्घ रुकारात् परस्य नकारस्य अपि नत्वं भवति। तिसृणाम् इत्यत्र तिसृणाम् इति भवति। पितॄणाम् इत्यत्र पितॄणाम् इति भवति। सो इन तिसृणाम् देयर इज षष्ठी बहुवचनम, बट देयर इज नो दीर्घादेश. We are not going to learn Tisru word, so that's not in the course, but still I'm telling Tisrunam ityatra dirgham na bhavati, अतः ह्रस्व रुकारात् अनन्तरं विद्यमानस्य नकारस्य णत्वं, पितॄणाम् इत्यत्र दीर्घ रुकारात् अनन्तरं विद्यमानस्य नकारस्य णत्वम्, इदमपि अव्यवहित रूपेण नकारः भवेत्, नो चेत् व्यवधानेन सह भवेत्। व्यवधानेन सह भवति चेदपि तत्र दोषः नास्ति। सो दैट्स द नेक्स्ट सूत्रम, अट् कुप्वाङ्नुं व्यवायेपि। सो अव्यवधान is previous सूत्रम, रसाभ्याम नून समानपदे व्यवधानस्य संदर्भेण अग्रिमं सूत्रमस्ति अट् कुप्वाङ्नुं व्यवायेपि। अट् क वर्ग प वर्ग, इग्नोर आम एंड नुम, एतैः व्यस्तैः यथासंभव मिलितैः। सो व्यस्तैः दे आर सेपरेटेड जस्ट वन बाय वन, यथासंभव मिलितैः और दे कैन बी टुगेदर। व्यवधाने अपि रसाभ्यां परस्य नस्य णः स्यात् समानपदे। सो पदे विद्यमानात् रेफात् शकारात् वा परस्य नकारस्य अट् इत्यादीनां व्यवधानेणत्वं भवति। अनेके वर्णाः व्यवधान रूपेण भवितुम् अर्हन्ति, परन्तु सर्वेपि अट् कूपु आङ्नुम् इत्येतेभ्यः एव भवेयुः। सो अट् इज इजी टू अंडरस्टैंड। सर्वे स्वराः हकारः यकारः वकारः ह य व र ट। र इज नॉट टू बी टेकन बिकॉज र इज निमित्त इटसेल्फ। रकारस्य निमित्तत्वेन ग्रहणात् व्यवधानं नैव संभवति। सो शरीराणि इत्यत्र केवलम् आकारस्य एव व्यवधानमस्ति। रेफात् अनन्तरम् आकारः, तत्र नकारः, तस्य नकारः भवति। कु इत्युक्ते क वर्गीय वर्णः, पु इत्युक्ते प वर्गीय वर्णः, नुम् इति जस्ट लाइक द प्रीवियस केस अनुस्वारार्थम। नुम् इत्यनेन अनुस्वारस्य निर्देशः भवति। आंग एंड नुम इत्यस्य उपयोगः धातु प्रक्रियायाम् अस्ति, तस्य सुबन्त प्रकरणे उदाहरणानि न सन्ति। रुवर्णादनस्य अणत्वं वाच्यम् इति वार्तिकम् अपि अत्र प्रवर्तते। तत्र रुवर्णादनन्तरम् अडादीनां व्यवायेपि नकारस्य णत्वम् अवश्यमेव प्रवर्तते। So examples, most of you must have taught these examples to your students. So there is nothing new over here. Swarasya vyavadhanam guruna, vishena, hakarasya vyavadhanam barhani, refatanantaram hakara asti.
यकारस्य व्यवधानं कार्याणि रेफादनन्तरं नो चेत् षकारादनन्तरं यकारः अस्ति। वकारस्य कवर्गीयस्य पवर्गीयस्य बहूनामेकत्वरूपेण व्यवधानं ऋकारस्य सन्दर्भेण एंड सो ऑन यू कैन टेक अ लुक एट इट। अट्कुप्वाङ्नुं व्यवायेपि इति किमर्थम्? अन्यः वर्णः अस्ति। आर्तेन तकारस्य व्यवधानमस्ति, अर्गलेन लकारस्य व्यवधानमस्ति, पृष्ठेन टकारस्य व्यवधानमस्ति इत्यत्र कुत्रापि णत्वं न भवति। एंड फाइनली द लास्ट सूत्रम पदान्तस्य नकारस्य णत्वं न भवति। समानपदे रसाभ्याम अट्कुप्वाङ्नुं व्यवाये अपि पदान्तस्य नकारस्य णत्वं न भवति। सो सिंपल मीनिंग णत्व प्रकरणस्य सूत्रैः पदान्त नकारस्य णत्वं न भवति। रामान्, वृक्षान्, चरन् शत्रु प्रत्ययान्त शब्दः, पितॄन्, पूषन्, ब्रह्मन् इत्यादिषु पदान्त नकारस्य णत्वं न भवति। So that's it. Samapayamaha. Vidyaji, you wanted to say something. You have typed something over here, but I don't know whether this is a comment or this is a question. So if you want to say, you can raise your hand. Tatra adhodattanam उच्यताम्। महोदय, तत्र भगिन्या किमपि पृष्टं किल, तत्र तस्याः प्रश्नः एवमिति मन्ये, तत्र शकारोत्तर अकारः अस्ति, तदनन्तरं नकारः भवति वा इति प्रश्नः इति मन्ये। तत्र हे पूष्टन् इत्यत्र साक्षात् शकारस्य अनन्तरं नकारः न वर्तते, अकारः वर्तते, परन्तु अट्कुप्पाङ् अट्कुप्पाङ् दैट इज दैट हे पूषण इति पदान्तस्य इति उदाहरणं दत्तमस्ति। तत्र अट्कुप्पाङ् व्यवायेपि रसाभ्यां नोण समानवे सर्वमेव अनुवर्तते। If the question, there may be multiple questions. So first thing is that pushan ityatra shakarat anantaram akarah asti. Tadanantaram pushna ityatra akarah nasti. So you can directly use rashabhyam nona samanapade. When it comes to padantasya, let's actually go to the slide of padantasya where padantasya is being taught, and you will see the meaning and then it will be clear. Padantasya nasyanatvam nasyat, and the entire sutra means samanapade rashabhyam अट्कुप्वाङ्नुं व्यवाये अपि पदान्तस्य नस्यणः न भवति। सो द इसेंशियल मीनिंग इज णत्व प्रकरणस्य सूत्रैः पदान्त नकारस्य णत्वं न भवति। सो हे पूषन् इत्यत्र शकारात् अनन्तरं व्यवधानम् अस्ति स्यात्, परन्तु तत्र व्यवधानम् अस्ति उत नास्ति इत्यस्य चिन्तनं नावश्यकम्। णत्वं केनचित् सूत्रेण सम्भवति, तत् नत्रम् अणत्वम् अत्र निषिध्यते। So whether there is a vyavadhana or not, this analysis is needed if you want to distinguish between 841 versus 842. रसाभ्याम नोण समानपदे versus अट्कुप्वाङ्नुं व्यवायेपि। परन्तु नत्वं न भवति इति वदामश्चेत् केनापि सूत्रेण नत्वं प्रवर्तेत अत्र न भवति इत्येव आशयः। अतः तादृशः भेदः अत्र न क्रियते। Anyway, clear? Okay. Anyway, so adho abhyasa pustakasya purnam. Please do it regularly. It will be extremely hectic towards the end of the course. Words are going to be more and more complex as the course proceeds. Adho dattanam shabdanam supratyam vihaya. So prathama ekvachanam sambuddhim cha vihaya anyaha prakriyaha lekhanyaha. So the papi shabda that was given in the yesterday's class, but saptami bahuvachanam requires adesha pratyayoho. So you might not have done it yesterday. So avashishta saptami bahuvachanasya prakriya. Same for hu. अवशिष्टा सप्तमी बहुवचनस्य प्रक्रिया, एंड देन वणिज प्रशाम मधुलिह वाच गिर अर्चिस एते सर्वेपि शब्दाः तत्र सुप्रत्ययं विहाय संबुद्धिं विहाय अन्याः प्रक्रियाः लेखनीयाः। Hopefully you will be able to write all prakriyas. If you are stuck somewhere and if you come across a situation where a sutra is not taught, you can send a message and then I'll adjust the exercises. But otherwise, this should be worked out. Let me repeat this again. Please do it on a priority basis. Otherwise, you will not learn Subanta Prakaranam. And then if I ask you to submit, I'm thinking of asking everybody to submit because I don't want people to just sit in the class silently without doing anything. So I will eventually ask you in some or the other form to submit. So please make sure that you keep your Abhyasa Pustakam ready. These are the sutras that we have studied. Atra prashnaha na santi chet samapayama. So in fact, let me go to the sutra list. So we have talked about Varna Karyani and we have talked about Tripadi Karyani. Now what is most important stuff that is remaining is all the Anga Karyas. So atra very first slide. अत्र अस्ति सुप्रत्ययस्य आदेशाः अंगकार्यं. These are the two most important things that are remaining, and that will be the
subject matter starting the next week. So we will talk about Nadi Samya and Ghi Samya in the next week. So that's this one, Nadi Karyam and Ghi Karyam. After that, we will talk about Sarvanama Sthana Karyam, then Pratyadeshas and Bhakaryas, and finally we will talk about, and then finally remaining Anga Karyas, and then Sarvanama Shabdaha, Anena Prakarena Subanta Prakaranasya Samaptihi Agre class 50 ityatra bhavishyati. If there are no questions, समापयामः. अग्रिमसप्ताहे नियमितरूपेण कक्षाद्वयं भविष्यति. अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता वेदानामुपकाराय तस्मै पाणिनये नमः. शब्दब्रह्म समाराध्य कृतवान्यो विलक्षणं सर्वाश्चर्यमिदं शास्त्रं तस्मै पाणिनये नमः. येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः. धन्यवादः.